हरे राम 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 श्री राम संकीर्तन की जय। श्री हरे नमः श्री हरे नमः श्री हरे नमः गोविगा जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय। இப்போ வந்து நாம் ஸ்ரீமத் பாகவதத்தில் 6ஆம் ஸ்கந்தம் பூர்த்தி பண்ணியிருக்கோம். இப்போ 7ஆம் ஸ்கந்தம் முதல் அத்தியாயம் பாராயணம் பண்ணணும். ஓம் நமோ பகவதே வாசுதேவாய பாராயணம் பண்ணலாம். ஸ்ரீமத் பாகவத மகாபுராணம் சப்தமஸ்கந்தः अथ प्रथमाध्यायः राजोवाच समप्रिय सुहृद् ब्रह्मण बोधानं भगवान् स्वयं इन्द्रस्याते कथं दैत्यान् अवदित्य विषमो यदा न ह्यस्यार्थः सुरगणैः साक्षात् निश्चयसात्मनः नैवास्वरूप्य विद्वेषो नोत्वेगश्चागुणस्य हि यदि न सुमहाभाग नारायणगुणान् प्रति संशयसु महां जातस्तद्भावश्चेत्तुमर्हति। श्रीशुकोवाच साधुपृष्ठमहाराज हरिचरितमद्भुतं यद्भागवतमाहात्म्यं भगवद्भक्तिवर्धनं गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः नत्वा कृष्णाय मुनिये खादयिष्य हरे कदां निर्गुणो अभिह्यजो अव्यक्तः भगवान् प्रकृते परः स्वमाया गुणम् आविश्य वाद्यपातकदां गतः सत्त्वं रजस्तमे इति प्रकृतेनात्मनो गुणः न देशां युगपत्राजन् हरास उल्लासे एव वा जयकालित्व सत्त्वस्य देवर्षिणे रजसो असुरान् तमसो यक्षरक्षांसि तत्कालानुगुणो अवचित् ज्योतिरादिर्भावादि सङ्कतान्न विविच्यते विदन्त्यात्मानमात्मस्थं मदित्वा कवयो अन्दतः यथा सदृक्षो परः आत्मनः परहो रजः सृजत्येष तदकस्पमा यया सत्त्वं विचित्रासु सुरीरं सुरेश्वरः सयिष्यमाणस्तम ईरयित्यसौ कालं चरन्तं सृजति स आश्रयं प्रधानपुंजं नरदेव सत्यकृत्ते ययेष राजन्नपि कालयेषिता सत्त्वं सुरानीकम् इवैद यत्यतः तत्प्रत्यनीकान् असुरान् स्वरप्रियः रजस्तमस्कान् प्रमिणोत्युरुसवाः अत्रैव उदाहृतपूर्वम् इतिहाससुरशिना रीत्या महाक्रतुराजन् पृच्छते अजातशत्रवे दृष्ट्वा महात्पदं राजसूय महाक्रतौ वासुदेवे भगवती सायुज्यं चेदि पुपुजः तत्रासीनं सुरऋषिं राजा पाण्डसुतक्रतौ अप्रच विस्मितमना मुनीनां शृण्वतामि तं विदुषोवाच अहो अत्यद्भुतं चेदत् दुर्लभ एकान्तिनामपि वासुदेवे परे तत्त्वे प्राप्तिश्चैत्यस्य विद्विषः एतद्वेदितुम् इच्छामः सर्व एव वयं मुने भगवन्निन्तया व्યેन विद्विजस्तमसि वापादितः तमकोशसुतभाव आरोप्य कलभाषणात् सम्प्रत्यमर्षि गोविन्दः तन्दभक्तस्य दुर्मतिः सबुधरासकृत् विष्णुं यद्ब्रह्म परमव्ययं शत्रुर्न जातः जिह्वायां नान्तं विविशदस्तमः अदं तस्मिन् भगवतिः दर्वग्राहतामणिः पश्यतं सर्वलोकानां लयमीय दुरञ्जसा एतत् भ्राम्यति मे बुद्धिः दीपाच्चिरिव वायुना ब्रूहि एतत् अद्भुततमं भगवंस्तत्र कारणं श्रीशुकोवाच राक्षस्तत्वच आगन्यः नारदो भगवान् ऋषिः दृष्टप्राह तमाभाष्य शृण्वत्यास्तत्सदकदाः नारदोवाच निन्दनस्तव सत्कारान्यकारार्थं कलेवरं प्रधानपर्यो राजन् अविवेकेन कल्पितं हिंसा तत् अभिमानेन दण्डपारुष्ययोर्व्रजता वैषम्यमिह बोधानं ममाहमिति पार्थिव यन्निमित्तो अभिमानो अयमे यत्पदार्थ प्राणिनां पथः तदा न यस्य कैवल्यात् अभिमानो अखिलात्मनः परस्य तमकर्तुर्हि हिंसा केनास्य कल्प्यते तस्मात् वैरणपन्थेन निर्वैरेण भयेन वा स्नेहात् कामेन वा युञ्चात् कथञ्चित् नेक्ष्यते पृथक् यदा वैरणपन्थेन मध्यस्तन्मयतां यात् न तदा भक्तियोगेन इति मे निश्चिता मतिः क्रीडके संस्कृता वृत्तः कुट्यायं तमनस्मरण संरम्भभययोगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवती मायामणि ईश्वरे वैरेण बोधपाप्मानस् तमाभुर् अनुचिन्तया कामद्वेषात् भयात् स्नेहात् यदा भक्त्येश्वरे मनः आवेश्य तदकं हित्वा बहवस्तद्गतिं गतः गोप्यः कामात् भयात् कंसद्वेषात् चैत्यादियो नृपाः सम्बन्धात् वृष्णयः स्नेहात् भक्त्या वयं विभो कथमो अभिनवेनः स्यात् पञ्चाणं पुरुषं प्रति तस्मात् केन अभि उपायेन मनः कृष्णे निवेशयेत् मातृससह्य वैश्वचैत्यो तन्द्रभक्तश्च पाण्डव पार्षदप्रवरव विष्णोर विप्रसाभात् पदच्युतौ विदुषोवाच कीदृशकस्य वा सावहो हरिदासा अभिमर्शनः अशत्यै वा पादि हरिरेकान्तिनां भवः देहेन्द्रिय आसुहीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बद्धम् एतदाख्यातुमर्हसि। नारदवाच एकदा ब्रह्मणः पुत्र विष्णुलोकं यदृच्छया सनन्तनादियो जग्मुश्चरन्तो भुवनत्रयम्
भुवनत्रयं पंचषट्टायनार्पावः पूर्वेशमपि पूर्वजः दिक्पासः शिशुनमत्वः वास्तवतान् प्रतिषेधताम् असमन्नुकपिता एवं युवां वासं न चार्थतः रजस्तमप्यं रहिते पादमूले मदितृषः पाविष्टमासरिं योनिं बुबालिषुव यादमास्पतः एवं सप्तस्वपवनात् पतन्तौ तैः कृपालुभिः प्रोक्तो पुनः जन्मभिर्भां त्रिविर्लोहाय कल्पतां चक्षादितौ ततेह पुत्रो दैत्यदानवपन्थितवो हिरण्यकशिपुर्ज्येष्ठो हिरण्याक्षाण्यस्ततः हदो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याक्षो हदरोत्तारे विप्रदा सौघरं बभुः हिरण्यकशिपुर्पुत्रं प्रह्लादं केशवप्रियं जिगांसुर अघरोन्नाना यादना मृत्युहेतवे सर्वभूतात्मबोधं तं प्रशान्तं समदर्शनं भगवद्तेजसस्पृष्टं नाशक्नोत् हन्तुमुद्यमैः ततस्तौ साक्षसौ जातः केशिन्यं ऋषभसुतः रावणकुम्भकर्णस्य सर्वलोकोपतापनौ तत्राभिराघवो भूत्वा न्यहनच्छापमुक्तये रामवीर्यं श्वसति मार्कण्डेयमुखमुखात् प्रभो तावेव क्षत्रियो जातः मातृशास्त्रात्मजो दव अधुना सावनिर्मुक्तव कृष्णचक्रहदां हसौ वैराणबन्धति वृणः ध्यानेन अच्युत सात्पदां नीदौ पुनः हरिः पार्श्वं जगपदे विष्णुपार्षदौ युधिष्ठिरोवाच वित्तेषु दयिते पुत्रे कस्मादासीन् महात्मनिः कथमासीत् वित्तेषु दयिते पुत्रे कथमासीन् महात्मनि ब्रूहि मे भगवन्येष प्रह्लादस्य अच्युतात्मता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरितोपक्रमे प्रथमोऽध्यायः श्रीहरि नमः श्री हरि नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अद्वितीयोऽध्यायः नारदोवाच प्रादर्येवं विनिहति हरिणा क्रोधमूर्तिनः हिरण्यकशिपुराजन पर्यतप्यतृषा शुचा आहच्छेदं वृषापूर्णः सन्तष्टस्तशनच्छतः कोपज्वलद्भ्यां चक्षुष्भ्यां निरीक्षन् ध्रुवमम्बरं हरळदंष्ट्र उक्रदृष्ट्या दुष्प्रेक्ष्य भृगडिमुगः सोळमुत्यम्य रसरसि दानवानितमब्रवीत् भोभो दानवदैत्यया त्रिमूर्तस्त्रयक्षसम्बर सदबाहो हयग्रीव नमुचे पाह इल्वल विप्रसिद्धे मम वचः पुलोमण्ड सगुणातयः शृणुता अनन्तरं सर्वे क्रियतामासुमाचिरं सपत्निकादितः श्रुत्रप्रादाम्येत इति सुहृत्पाष्णिप्राग्राहेण हरिणा समेनाप्युपदापणिः तस्य त्यक्तस्वभावस्य कृणिर्मायावणौकसः भजन्तं भजमाणस्य बालस्य वास्तिरर्पणः मच्छूलभिन्नग्रेपस्य भूरिणा रुधिरेण वै रुधिरप्रियं तर्पयिष्ये भ्रातरं मे गतव्यतः तस्मिन् गूढे अहृदे नष्टे कृतमूले वनस्पतौ इडवायुव शुष्यन्ति विष्णुप्राणा इव दिवौकसः तावत्याद भूमिं योजम विप्रक्षत्र समेधितां सोदयत्वं तपो यज्ञस्त्वाध्याय व्रतदानिनः विष्णुध्वजक्रियामूल यज्ञो धर्ममयो पुमान् देवर्षिपितृबोधानं धर्मस्य च परायणं यत्र यत्र त्वजाघावपेद वर्णाश्रमाश्रयक्रियाः तं जनपदं यादः सन्दीपयत् भविष्यत् इति ते वर्तनिर्देशम् आदाय सरसा आतुराः तदा प्रजानां कथनं विदधुः कथनप्रियः पुरग्रामरुचिदानक्षेत्र रामाश्रमाकरान् केडगर्भडघोषांशः ततहुः पतनानि च केचित् कनित्रे विविधुः केचित् कनित्रे विविधुः सेदुप्राहारगोपुरान् आदिव्यांश चिच्चिदर्वृक्षान् केचित् परशुबाणयः प्रादहन शरणान्यञ्जे प्रजानां ज्वलितोन्मुखैः एवं प्रकृते लोके दैत्येन्द्र अनुचरैर्मुहुः एवं देवापरित्यज्यपुपि चेरुरलक्षिताः हिरण्यकशिपुर्प्रादुः सम्परेतस्य दुःखितः कृत्वः गडोदगादीनिः प्रातृपुत्रान् असन्त्वयत् सगुणिं संवरं दृष्टं बोधसन्तापनं प्रथमनाहलनाभं महानाभं हरिश्मश्रमतोत्कचम् तन्मादरं वृषापाणं तिथिं च चरणिं गिरः सक्ष्णया देशकालज्ञ इदमाह जनेश्वर हिरण्यकशिपुरुवाच अम्बम्ब हे वधूपुत्रा वीरमार्हत शोचितं अभिमुखे श्लाघ्यः सुराणां वद ईप्सितः बोधानामिह संवासः प्रभायामिव सुव्रते दैवेनैकत्र दीनानाम् उन्नीतानां स्वकर्मभिः नित्यम् आत्मा अव्ययः सुप्तः सर्वकः सर्ववित्परः दत्ते असौ आत्मनो लिङ्गम मायया विसृजन् मुगुणान् यदां वसा प्रचलता तर्व अभिच्छला इव चक्षुषा भ्राम्यमाणेन दृश्यते क्षणदीपभोः एवं गुणे भ्राम्यमाणे मनस्यविकल्पमाने यादि तत्साम्यतां पत्र ह्यलिङ्गलिङ्गवाणिव एष आत्मविपर्यासो ह्यलिङ्गलिङ्गपावनः एष प्रियैर्योगो वियोगः कर्मसंस्कृतिः सम्भवस्य विनाशश्च शोकश्च विविधस्मृतः अविवेकस्य चिन्ता च विवेकस्मृतिरेव च अत्र भूता हरन्तीमिमम् इतिहासं पुरातनं यमस्य प्रेतपन्तूनां संवादं तं निबोधत उषे नरेश अबुद्राजा सुयज्ञ इति विश्रुतः सपत्ननिहतो युद्धे जातयस्तम् उपासत विष्णुरत्नकवचं विपृष्टाभरणवस्त्रजं
शरणिर्भिन्न हृदयम शयानम असुगापिलम बहिर्नकेशं तस्ताक्षं तपसः तष्टतच्छतम रजकुण्डमुखम्भोजं चिन्नायुधभुजं मृदे वशिनरन्त्रं विधिना उशिनरन्त्रं विधिना तदा कृतं पदिं महिष्य प्रसमीक्ष्य दुःखितः हतास्मदादेति करेरुरो प्रशमक्रन्त्यो मुखस्तत् पदयोर्पापदन् उदत्य उच्च दैतङ्क्रि पङ्कजं चिन्त्यन्त्य असहे कुशकुङ्कुमारुणैः यशस्तकेशाभरणः शुचं दृढाम सुजन्त्य आक्रान्तनया विले विरे अहो वितत्राकुरुणेन न प्रभो भवान् प्रणीतः दृगगोचरामत्रसाम उसीनरणमसिद्वत्तिदः पुरः कृतो अधुना येन शुचं विवर्तनः त्वया कृतज्ञेन वयं महीपदेः कथं विना स्याम सुहृत्तमेन तेः तत्राणुज्ञानं तपवेरपादयोः शुश्रूषदीनां दश यत्र यास्यसि एवं बलपदीनां वैः परिकृत्य मृतं मत्पदिमे अनिच्छदीनां निर्हारम् अर्को अस्तम संयवर्तते तत्रः प्रेतपन्तुणम् आश्रित्य फलिते विधम आहुदानं बालको भूत्वा यमस्वयम् उपागतः यमोवाच अहो अमिषं वयसाधिकाणां विपश्यतं लोकविधिं विमोहः यत्र कतस्तत्र कथं मनुष्यं स्वयं सधर्म अभिशोचन्त्यपार्थम् अहो वयं तन्यतमाख्य तत्र त्यक्तप्रदृप्यं न विचिन्तयामः अवक्षमाण अबलः प्रकातिभिः स रक्षति यो हि गर्भे ये इच्छये स सृजति इदमपि यो ये एव रक्षत्यवलम्पते च यः तस्याबलाग्रीडनम् आहुरीषि दूरश्चराचरम निग्रह संग्रहे प्रभुः पदिच्छुतं दृष्टरक्षितं गृहे स्थितं तद्विहतं विनश्यति जीवत्यानादो अभिहितदीक्षदो वणिः गृहे अभिगुप्त अस्य हदो न जीवति बोधानि तैस्ते निजयोनि कर्मभिः भवन्ति कालेन भवन्ति सर्वशः न तत्र आत्मा प्रकृता भवि स्थितस्तस्या गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहतं यथा पृथक् भौतिकमीयते गृहं यदोदकैः पार्थिवदैजसेञ्चनः कालेन जातो विकृतो विनश्यति यदा न लोतारुषपिण्डयीयते यदा निलोदेह गतपृथक् स्थितः यदा न सर्वकदं न सज्जते तदा पुमान् सद्वगुणाश्रयपरः सुयज्ञनन् वयं सेते मूढा यमुनशोचतः यशोदहो यो अणुभक्तेः स न दृश्यते कर्किचित्ते न शोधनान् वक्तायं मुख्यो अप्यत्र महानसुहो यस्त्वेन्द्रियवान् आत्मा स चान्यः प्राणते योः बोधेन्द्रियमनोलिङ्गान् देहान् उच्चावचान् भजत्य उत्सृजति ह्यन्यस्तच्छापि स्वेन तेजसा यावल्लिङ्गान् विदो ह्यात्मा तावत् कर्म निबन्धनं ततो विपर्यः क्लेशो मायायोगः अनुवर्तते यतता अभिनिवेशो अयं यत् गुणेषु अर्थदृक्वचः यदा मनोरथस्वप्नः सर्वमैन्द्रियघममृषः अद नित्यमनित्यं वा नेह शोचन्ति तत्त्वतः नान्यता शक्यते कथं स्वभावः शोचतां विधि लुप्तगविविनेह कश्चित् पक्षिणां निर्मितो अन्तगः विदत्य जलं विदधे तत्र प्रलोभयन् कुलिङ्गमिदनं ततः विचरत् समदृश्यत तयो कुलिङ्गी रसगसः लुप्तकेन प्रलोभितः सा सज्जत शुचस्तन्त्यां महिषी कालयन्त्रिता कुलिङ्गस्तं तदा आवन्नाम निरीक्षः प्रसुदुःखितः स्नेहत अकल्पकृपणः कृपणं भज्यते वयत् अहो अघरणो देवः स्त्रियः अघरणीया विभुः प्रबणमाणशोचन्त्या देनया किं करिष्यति कामं नयतु मां देवः किमत्तेनात्मनो हि मे दीनेन जीवदा दुःखमणेन विदुरायुषा कथं त्वजादपक्षंस्थान् मातृहीनान् बिभर्म्यहम् मन्दवाक्य प्रतीक्षन्ते नीडे मे मातरं प्रजः एवं कुलिङ्गं बलवन्तमारात् प्रियावियोगादुरम् अश्रुकण्ठं स एव दम साहुनिक शरेणः विव्याधकालप्रहितो विलीनः एवं योऽयम् अवश्यन्त्य आत्मावायम् अबुद्धयः नयनं प्राप्स्यते शोचत्यः पदं वर्ष सदैरपि हिरण्यकशिपुरुवाच बाल एवं प्रवदति सर्वे विस्मितस्य सः ज्ञातयो मेनिर सर्वम् अनित्यम् अयदोत्थितं यम एतत् उपाख्याय तत्रैव अन्तर्दीयतः ज्ञातयो अविषयज्ञस्य सकुर्यत् साम्बरायिकम् अधशोचतमायोऽयं परं चात्मानमेव च क आत्मा क परो न मात्र स्वीयपारकी एव वः स्वपर अभिनिवेशेन विना ज्ञानेन मोपेदेहिनां नारदवाच इति दैत्यपदेर्वाक्यं तिथिराहन्य शश्नुषा पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे विचित्तम् अधारयत् श्रीहरे नमः गोपिकार्जुनस्मरण गोविन्द गोविन्द अथ तृतीयोऽध्यायः नारदवाच हिरण्यकशिपुराजन् अजयम् अजरामरम् आत्मानम् अप्रतित्वं तं एकराजं व्यदित्सत स देवी मन्दलत्रोन्यं तपः परमदारुणम् उत्पबाहो नवोदृष्टिः पादाङ्गुष्ठाश्रितामणिः जडादिदिभिः देजः सांवर्तर्क
संवर्तार्क इवांशुभिः तस्मिन् तपस्तप्यमाणे देवः स्थानानि वेजरे तस्मिन्मुत्तः समुद्बोध सदुमा अग्निस्तवोमयः दीर्घगोत्रम् अधोलोहानदपत्य विश्वगिरितः शुक्षुर्बुर्नत्युतन्वन्तः सत्पिपात्रिश्चचालभोः निवेदः शक्रः स्तारः जज्वलुश्च दिशो दश देन तत्ता दिवं त्यक्त्वा ब्रह्मलोकं ययुस्वरः दाद्रे विज्ञापयामासुः देवदेवे जगत्पतेः तैत्रेन्द्र तपसा तप्तः दिविस्तादं न शक्नुमः दास्य चोपशमं वमन विदेहि यदि मन्यसे लोहान यावन्नङ्क्ष्यन्ति बलिहारास्तवा विभुः दस्यायमहार लिङ्गसङ्कल्पश्चरदो दुश्चरं तपः सूर्यदं किं न विदितस्य तदा तवाधापि निवेदितः शुष्पः चराचरमिदं तपो योगसमाधिना आत्यास्ते सर्वदिष्टेभ्यः परमेष्टि निजासनम् अधः वर्तमानेन तपो योगसमाधिना कालात्मनश्च नित्यत्वात् सातिकिष्ये तदात्मनः अन्यदेदं विदास्ये अहम यदा पूर्वम् ओजसा किमञ्जः कालं विद्वतिः कल्पन्ते वैष्णवादिभिः इति शुश्रूम निर्बन्धं तपः परममास्थितः विदत्तस्वानन्तरं युक्तं स्वयं त्रिभुवनेश्वरः तवासनं तु जगवाम पारमेष्टं जगत्पतिः भवाय श्रेयसे बुद्धि क्षेमाय विजयाय च इति विज्ञापितो देवैर् भगवानात्मपूर्णः परितः भृगुदक्षाद्ययोः दैसेश्वराश्रमं न ततस्य प्रदिच्छन्नं वल्मीकतृणकीचकैः पिबलिकाभिराचीर्णं एतस्त्वं मांसशोणितं तवन्तं तपसा लोकान् यदा प्राविहितं रविं विलक्षः विस्मितप्राह प्रसन्न हंसवाहनः ब्रह्मवाच उत्तिष्ठ पत्रं ते लभसित्वा शिकाश्यपः वरदो अहमनुप्राप्तो वर्यतामीप्सितो वरः अत्राश्रमहमेदत्ते हृत्सारं महदत्पुदं दंसपक्षितदेहस्य प्राणह्यस्तशेरदेहे नैतत्पूर्वश्रेयश्चक्रुः न करिष्यन्ति चापरे निरम्बुद्धारयेत् प्राणन् क्व वै दिव्यसमासदं व्यवसायेन सिद्धे अनेन दुष्करेण मनस्विनं तपोनिष्ठेन भवता जितो अहमदिनन्तन तदस्ताशिषा सर्वं तदाम्यासुरपुङ्गपः मर्त्यसिद्धे अमर्त्यस्य दर्शनं नाफलं मम नारदवाच इत्युक्त्वा आदिभवो देवः पक्षिताङ्कं पिपीलिकैः कामण्डलो जलेन औक्षित् दिव्येन अमुकरे राधसा न तत् केचक वल्मीकात् सह वोज बलान्वितः सर्व अवयवसम्पन्नो वज्रसंहरणो युवा उत्थितस्तप्तहेमाभो विवा वसुरिवैदसः स निरीक्ष्याम्बरे देवं हंसवाहम् अवस्थितं ननामि सरसा भौम तत्तर्षणमहोत्सवः उत्थाय प्राञ्जलिः प्रह्प ईक्षमाणो दृशा विभुम हर्षाशुक्लकोद्भेदो गिरा गद्गदया गृणात् हिरण्यकशिपुरुवाच कल्पान्त्यकालसृष्टेन यो अन्तेन तमसा आवृतम् अभिव्यनक् जगदिदं स्वयं ज्योतिः स्वरोचिषा आत्मना त्रिविधा छेदम सुजत्यापतिलुं पतिः रजसत्तमो धाम्ने पराय महदे नमः नम आत्याय बीजाय ज्ञानविज्ञानमूर्तये प्राणन्त्रिय मनोबुद्धि विघारे व्यक्तिमीयुषे त्वं येशिषे जगदस्तस्तुषश्च प्राणेन मुख्येन पदिः स्पचाणां चित्तस्य चित्तेर्मणयन्त्रियाणां पदिर्महान्बोधगुणाशयेश त्वं सप्तसन्तूर्णविदनोषि तन्वा त्रयः चातुर्होत्रकविद्यया च त्वमेव आत्मपदमणादिर् अनन्तबाल कविरन्तरात्मा त्वमेव कालः अनिमिषः जनानाम् आयुर्लवात्यावयविः शिनोषि कूढस्थात्मा परमेष्टजो महांस्त्वं जीवलोकस्य च जीव आत्मा तत्परमनापरम् अप्यने च तेजश्च व्यतिरिक्तमस्ति वेद्यकलास्ते धनवश्च सर्वः हिरण्यकर्पासि बृहत्रिपुष्टः व्यक्तं विभुः सोलमिदं शरीरम येनेन्द्रियप्राणं मनो गुणांस्त्वं वंशे स्तुतो दामणिपारमेष्ट्य हव्यक्त आत्मपुरुषपुराणः अनन्तव्यक्तरूपेणः येनेदम् अखिलं तदं चिदचिच्शक्तियुक्तायः तस्मै भगवते नमः यदि दास्यस्य अभिमोदान् वरान्मेः वरदोत्तम बोधेभ्यस्तत्सुष्टिभ्यो मृत्युर्मा भून्मम प्रभोः नादर्बहिर्दिवान्नक्तम् अन्यस्मादपि चायुधिः न भूमः नाम्बरे मृत्युर्न नरैर्न मृगैरपि यशुभिर्वा असुमद्भिर्वा सुरासुरमहोरगैः यशुभिर्वा असुमद्भिर्वा सुरासुरमहोरगैः अप्रतित्वन्ततां यत्ते एकपत्यं च देहिनां सर्वेषां लोकपालानां महिमानं यदात्मनः तपो योगप्रभावाणां यन्नरिष्यति कर्कचित् श्रीहरे नमः शर्मशरि नमः गोपिकाजीवनस्मरणं गोविन्द गोविन्द अथ चतुर्थाध्यायः नारदवाच एवं व्रतः सतत्रिहिरण्यकशिपोरथ पादतत्तपसादिप्रीतो वरांस्तस्य सुदुर्लभान् ब्रह्मवाच दादे मे दुर्लभा पुंसां ज्ञानी प्रणीशे वरान् मम तदापि वितराम्यङ्गः वरान् यतिभिः दुर्लभान्
तदो जहाम भगवान् अमोघ अनुग्रहो विभुः भोजित असलवज्जनः स्तूयमानपचेस्परिः एवं लप्तवरो दैत्य विप्रथेममयं विभुः बहवत्यहरत्वद्वेषं प्रादुर्पदमनुस्मरन् स विजित्य दिश सर्वलोहंसत्रेण महासुरः देवासुरमनुष्येन्द्रान् गन्धर्वगरुडोरखान् सिद्धचारणविद्याधरान् ऋषीन् पितृपदीन् मनुन् यक्षरक्षपिशेचेशान् वेदबोधपदापदीनत सर्वसत्त्वपदीञ्चित्वः वसमाणिजोपस्पचित् जहारलोकपालनं स्थानानि सकतेजसा देवोद्यानश्रियाजुष्टमत्यस्ति स्म त्रिविष्टभमहेन्द्रभवनं साक्षात् निर्मितं विश्वकर्मणा त्रैलोक्यलक्ष्म्यायतनम् अत्युवासाखिलोत्तिमत् यत्र विक्रमसोबाणः महामारकतापः यत्र स्फटिककुट्यानि वैदर्यस्तम्भपङ्क्तयः यत्र वित्रविधारणिः पद्मरागासनानि च भयपिरणिपाशय्या मुक्ताधामपरिच्छतः ऊजत्भिर्नूपुरैर्देव्यः शब्दयन्त्यधितस्ततः रत्नस्थलेषु पश्यन्ति सदे सुन्दरं मुखं तस्मिन् महेन्द्रभवने महाबलो महामना निर्जतलोके एकराटे रेमे अभिवन्त्या अङ्ग्रियुगः सुरादिभिः प्रजाभितैर्वूर्जितषण्डशासनः प्रदाभितैर्वूर्जितषण्डशासनः समङ्गबन्तं मधुनोरु कन्तिना रुत्तताम्राक्षम् अशेषदिष्ण्यप उपासुदोपायन पाणिभिर्विना त्रिविस्तवो योगबलो जसं पदम् जहुर्महेन्द्रासनमोजसोऽस्तितम विश्वावसुस्तुम्बुरुः अस्मदातु यः गन्धर्वसिद्धा ऋषिः अस्तुवन्मुहुर्विद्याधरा अप्सरसश्च पाण्डव स एव वर्णाश्रमिभिः कृतिभिर्बोधिदक्षिणैः युज्यमानो हविर्वाहन अगृहीत स्वेन तेजसा अकृष्टपश्चातस्यासीत् शब्दत्वीपदीमहि तदा कामदुःखात्यस्तु नानाश्चर्यपदं नभः रत्नाकराश्च रत्नगंश्च तत्पत्न्यश्चोहुरुर्मिभिः क्षारश्रीकृतक्षौत्र तादिक्षौरामृतोदकाः शैलाद्रोणिभिराक्रीडम सर्वतुषु गुणानुक्रमः अधरलोकपालनं एक एव पृथक् गुणान् स इत्थं निर्जित खगुबेकराट् ऋषिकान् विप्रान् यदोपजोषमञ्चाणो नातृप्यत जितेन्द्रियः एवम् ऐश्वर्यमतस्य तृप्तस्योच्चास्त्रवर्तिनः कालो महान् विधीयायः ब्रह्मशापमुपेशः दस्योक्रदण्डसंविघ्नः सर्वे लोकाः सबालकः अन्यत्रालब्धशरणः शरणं ययुरच्युतं तस्य नमो अस्तु काष्ठाय यत्रात्मा हरिरीश्वरः यत्कर्माणि निवर्तन्ते शान्तसंन्यासिनामलः यदि देहे संयतात्मानः समाहितधियो अमलः उपदस्तु ऋषिकेशं विनेत्रवायुभोजनः तेषाम् आविरभूत्वाणि अरूपमेकनिस्वना सन्नादयन्ति ककुवः साधुनाम् अभयङ्करी मा वैष्णविबुधश्रेष्ठाः सर्वेषां पत्रमस्तु वः मद्दर्शनं हि बोधानं सर्वसेयोपपत्तये ज्ञातमे तस्य दौरात्म्यं तैतेय्या अवसतस्य च तस्य शान्तिं करिष्यामि कालं तावत् प्रतीक्षत यदा देवेषु गोषु विप्रेषु साधुषु धर्मे मयि च वित्वेष सभा आशु विनश्यति निर्वैराय प्रशान्ताय स्वसुताय महात्मने प्रह्लादाय यदा दृश्येत् हनिष्याभि वरोजितम् नारदुवाच इत्युक्ता लोहगुरुणा तं प्रणम्य दिवोगसः न्यवत्तन्त गदोत्पेख मेडिरे चासुरं हतं तस्य दैत्यपदे पुत्र चत्वार परमात्पुदाः प्रह्लाद अमुन्महांस्तेषां गुणैर्महदुपासकः ब्रह्मण्यशीलसम्पन्नः सत्यसन्तो जितेन्द्रियः आत्मवत् सर्वबोधानां एकप्रियसुहृत्तमः दासवत्सन्नताव्यङ्ग्रिः पितृवत् दीनवत्सलः भ्रातृवत् सदृशस्निग्धो गुरुषि ईश्वरभावनः विद्यार्थरूपजन्माद्यो मानस्तम्भविवर्जितः नोद्विग्नचित्तव्यसनेषु निःस्पृहः सुदेषु दृष्टेषु गुणेषु अवस्थदृक् तान्त्रियप्राणशरीरतिः सदाम प्रशान्तकामो रहितासुरासुरः तस्मिन् महद्गुणां रजन् गृह्यन्ते कविभिर्मुहुः अदे अधुना अभिधीयन्ते यथा भगवतीश्वरे यं साधुगादा सदसि विभव अभिसुरानृभः प्रतिमानं प्रकुर्वन्ति किमुदान्य भवातृषाः गुणैरलम् असङ्ख्यैर्माहात्म्यं तस्य सूच्यते माख्यात्म्यं तस्य सूच्यते वासुदेवे भगवति यस्य नैसर्गिकी गतिः यस्तक्रीडनखो बालहो जडवत्तन्मनस्तया कृष्णग्रहगृहीतात्मनवेद जगदितृशम् आसीनपर्यटन अश्नन् शयानपरिवन् ब्रुवन् आनसन्दत्त येदानि गोविन्दपरिरम्भितः क्वचित् वैकुण्ठचिन्ता चबलचेतनः क्वचित् हसति तच्चिन्ताह्लाद उद्गायति क्वचित् नदति क्वचित् उत्कण्ठो विलज्जनृत्यति क्वचित् तद्भावनायुक्तः स तन्मयो अनुचकारः क्वचित् उत्पलकस्तूष्णीम् आस्ते संस्पर्शनिवृतः अस्पन्दप्रणयानन्द सलिलामीलिदेक्षणः
स उत्तमश्लोकपदारविन्दयो निषेव्या किञ्चन सङ्कल्पतया तन्वन् परं निर्विधिमात्मनो दुत्सङ्गदीनान्यमनः समं यदात् तस्मिन् महाबाहवद महाभागे महात्मनिः हिरण्यकशिपुराजन् अकरोत् अहमात्मजे इति श्रुवाच देवर्षि यदिच्छामहो वेदितुं तव सुव्रतः यदात्मजाय सुत्ताय पिता दत्त साधुवेक्षगमपुत्रान् विप्रतिकूलान् स्वान् पितरः पुत्रवत्सलाः अबालवन्ते शिक्षात्तम नैव अगमपुरो यदा किमुदानुवसान् साधुंस तादृशान् गुरुदेवतान् एतत् कौतूहलं ब्रह्मन् अस्माकम् इदमप्रभो पितुपुत्राय द्वेषो मरणाय प्रयोजितः श्रीहरे नमः शरणं नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारदवाच पौरोहित्याय भगवान् व्रतः काव्यकलासुरैः सन्दामर्कौ सुदौ दस्यः दैत्यराजगृहान्तिके दौराज्ञा प्राविदं बालं प्रह्लादं के नयगोविदं पाठयामास दुहोपाद्यान् अन्यांश्चासुरबालकान् यत्र गुरुणा प्रोक्तं सुश्रव्य अनुभवाड च न साधु मनसो मेलहे स्वपरा असद्ग्रहाश्रयम् एकदा सुरराजपुत्रम् अङ्गमारोप्य पाण्डवः प्रप्रच्छगत्यदं वत्स मन्यते साधु यद्भवान् प्रह्लादवाच तत्साधुमन्यासुरवद्य देहिनां सदा समुद्विग्नधियाम् असद्ग्रहात् यत्पात्मपादं गृहमन्तकोपं वनं कदो यत् हरिमाश्रयेद नारदवाच श्रुत्वा पुत्रगिरो दैत्यपरपक्षसमाहितः यः स पुत्रिबालानां विद्यते परबुद्धिभिः सम्यक् विधात्यदाम बालहो गुरुगेः पुजादिभिः विष्णुपक्षैः प्रदिच्छन्नेन विद्येतास्य दीर्घ्यता गृहमाणीदम् आहूय प्रह्लादं दैत्ययाचकाः प्रशस्य श्लक्ष्णया वाचः समपृच्छन्त सामिभिः वत्स प्रह्लादपत्रन्ते सत्यं कथय मामृषा बालान् अदि कुतस्तुभ्यं येष बुद्धिविपर्ययः बुद्धिभेदपरकृतो उदाहोदे स्वदो अभवत् बन्ध्यतां स्वदुकामाणां गुरुणां कोलनन्तन प्रह्लादवाच स्वपरश्चेत्य असद्ग्राहः पुंसां यद्मायया कृतः विमोहितधियम दृष्टस्तस्मै भगवते नमः स यदानुव्रत पुंसां पशुबुद्धिर्विभिद्यते अन्य एष तथान्यो अहमिति वेदकथा सदि स एष आत्मा स्वपरित्यबुद्धिभिः दुरत्यय अनुक्रमणो निरूप्यते मुख्यन्ति यत्पद्मनि वेदवादिनो ब्रह्मादयो ह्येष वृणत्ति मे मदिम यदा ब्राह्म्यत्ययो ब्रह्मन् स्वयम् आकर्ष सन्निधव तदा मे विद्यते चेत् चक्रपाणि यदृच्छया यदा ब्राह्म्यत्ययो ब्रह्मन् स्वयम् आकर्ष सन्निधव तदा मे विद्यते चेत् चक्रपाणि यदृच्छया नारदवाच एतावत् ब्राह्मणाय उक्त्वा प्रराम महामतिः तं निर्वत्स्यात् कुपितः स दीनः राजसेवकः आनीयदम् अरे वेत्रम् अस्माकम् ऐशस्करः कुलाङ्गारस्य दुर्बुद्धिश्चतुत्व अस्योदितो दमः दैदेय चन्दनवने जादो अयम खण्डकत्रमः यन्मूलपरसोर् कृष्णनाला इदो अर्वगः इति तमत् विविधो वायित् वेषयंस्तर्जनादिभिः प्रह्लादं ग्राहयामास त्रिवर्गस्य उपादनम् तदीयनम गुरुज्ञात्वा न्यादज्ञेयश्चतुष्टयं तैतेन्द्रं दर्शयामास मातृमृष्टमलं कृतं पादयोपैतं बालं प्रतिनन्त्य आशिषासुरः परिष्वज्य चिरं दर्प्यं परमामाप निर्विद्यम् आरोप्याङ्गम् अवक्राय मूर्तन्यश्रुकलाम्बुभिः आसिञ्जन् विकसत् वक्त्रमिदमाह युधिष्ठिर हिरण्यकशिपुरुवाच प्रह्लादानुच्छतां तादस्पदितं किञ्चिदुत्तमं कालेन इदापदा आयुष्मन् यदशिक्षत् गुरोर्भवान् प्रह्लादानुच्छतां तादस्पदितं किञ्चिदुत्तमं कालेन इदापदा आयुष्मन् यदशिक्षत् गुरोर्भवान् प्रह्लादवाच श्रीप्रह्लादवाच श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनं श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् यदि पुंसार्पिता विष्णौ भक्तिश्च नवलक्षणा क्रियते भगवत्यत्त तन्मन्ये अधीतमुत्तमं निसंवेदत् सुदवचो हिरण्यकशिपुस्ततः गुरुपुत्रमुपाच्छेदं वृषा प्रस्फुरितातरः ब्रह्मबन्धु किमेदत्ते विवक्षं शयदा सदा आसारं ग्राहितो बालो मामनातृत्य दुर्मदे सन्ति ह्यसाधवो लोके दुर्मैत्रश्चत्मवेशिनः देशां वदत्यहं काले लोकपादिकिनामिव गुरुपुत्रवाच नव प्रणीतं न परप्रणीतं सुदो वदत्येष दवेन्द्रशत्रो नैसर्गिकीयम मधिरस्य दाचन नियच्छ मन्यम कददास्ममानः नारदवाच गुरुणैव प्रतिपक्तो भूयः आहासुरसुदम न चेत् गुरुमुखीयं ते कृतो अवत्रासदीमदिः
प्रहलादोवाच मदिर्न कृष्णे परतस्पदोपामितो अभिपत्येत गृहप्रधानम् आदान्त गोपीर्विशतां तमिश्रं पुनः पुनः चर्वित सर्वनाणाम् अरे विदुस्वार्थकदिं हि विष्णुं दुरासयाये बहिरत्तमानिनः अन्धायतान्तिरुपनीयमाना वाचिदन्त्याम् उरुदां निबत्ताः नैषां मध्यस्तावत् उरुक्रमाग्रीं स्पृशत्यणत्तावगमो यदत्तः महीयसम्पादरजोभिषेकं निष्किञ्चनानां न वृणीत यावत् एतुक्तो वरदं पत्रं हिरण्यकशिपो रुषा अन्धिकृतात्मा स्वत्सङ्गान् निरस्यत महीतले आहमशारुषाविष्टः कषायबोधलोचनः वत्यताम् आस्मयं वद्य निस्सारयत नैऋताः अयं मेह प्रातः सो अयं हित्वा स्वान् सुहृदातमः पृथिव्यहन्तुर्य पादो विष्णुदासो वदर्च्छति विष्णुर्वा सात्वसो किं न हरिष्यत्य असमञ्जसः सौहृदमदुस्त्यजं पितुराहात्य पञ्चहायनः परो अप्यपत्यं हितकृत्यादौषधं स्वदेहजो अप्यामय वत्सुदो असितः चिन्त्या तदङ्गम यदुदात्मनो अहितं तेषां सुखं जीवदीयत्पिपर्जनात् सर्वोपायेन हन्तव्यः संभोज शयनासनैः सुरलिङ्गधरः शत्रुर्मुनेर्दुष्टम् इव इन्द्रियम् नैरुदास्ते समादिष्टावत्रवः सोलपाणयः दिग्मदंष्टाकरालास्यास् ताम्रमश्रूर्शिरोरुहः अदन्तपैरवन्नादं सिन्धिबिन्दीदिवादिनः आसनं चाहनच्चूलैः प्रह्लादं सर्वमज्मसु हरे ब्रह्मण्यानित्यस्य भगवत्यखिलात्मनि युक्तात्मन्यबला आसन अपुण्यस्यैव सत्क्रियः युक्तात्मन्यबला आसन अपुण्यस्यैव सत्क्रियः प्रयासे अपहते तस्मिन् दैत्येन्द्रपरिसङ्गितः चकरः तत्त्वतोपायन निर्बन्धेन युधिष्ठिरः दिग्गजेतान्तशोकश्च अभिचारपपादनैः मायाभिः सन्निरोधश्च गरदाणैरभोजनैः हिमवायुवग्निसलिलैः पर्वताक्रमणैरपि न शशाक यदा हन्तुम् अपावम् असुरसुतं चिन्तां तिर्कतमां प्राप्तस्तत्कर्तुं नाप्यपद्यते एष मे प्रसादुक्तो वधोपायस्य निर्मितः ते दैस्ते द्रोहिरसद्रद्मयिर्योगमुक्तः स्वेनैव तेजसा वर्तमाना विदुरैः बालो अप्याचडधीरयम् न विस्मरति मे अनाद्यं सुनस्यैव इव प्रभुः अप्रमेय अनुभावो अयम् अहुदश्चित्तपयो अमरः नूनमेतद्विरोधेन मृत्युर्मे भविता न वा यदिदं चिन्तया किञ्चिन् म्लानश्रियम् अधोमुखं चण्डामर्क औसनशव विविक्तः इति वोचतुः जिदं त्वयैकेन जगत्त्रयं ब्रुवद्विजृम्भणस्त्रस्त समस्तदिष्ट्यमं न तस्य चिन्त्यं दवनादचक्ष्महे नवेशुषुणम गुणदोषयोस्पदम् इमं तु पाशे वर्णस्य वत्पः विदेहि वेदो न फलायते वेदा वत्यश्च वंसां वयसा आद्यसेवह्या यावत् गुरुर्भार्गव आगमिष्यति तदेति गुरुपुत्रोक्तम् अनुज्ञायेदमब्रवीत् धर्मा ह्यस्य उपदेष्टव्या राक्त्यं ये गृहमेदिनां धर्मवत्तं च कामं च नितरां चाणपूर्वशः प्रह्लादयो ऊचदु राजन् प्रश्रितावनदायच्च यथा त्रिवर्गं गुरुभिरात्मनेः उपशिक्षितं न साधुमेन तत्शिक्षां त्वन्तरामोपवर्णितां यदा आचार्य परावृत्तः गृहमेदीयकर्मसु वयस्सिर्बालकैस्तत्र सोबहूतकृतक्षणैः आददानशक्षणया वाचा प्रत्याहूय महापतः उवाच विद्वांस्तन्निष्ठां कृपया प्रहसन्निव तेद तत्तु गौरवात् सर्वे त्यक्तक्रीडापरिच्छतः बालनदूषितधियोः त्वन्तरामेरिदेहिः अर्जुवासुतराजेन्द्रतन्यस्तहृदयक्षणः ताणाः करुणो मैत्रो महाभागवतासुरः ஸ்ரீஹரே நமः ஷர்மிஷரே நமः கோபிகாஜீவனஸ்மரண கோவிந்த கோவிந்த. அடுத்தது அருமையான பிரகலாத உபதேசம் குழந்தைகளுக்கு, அசுர குழந்தைகளுக்கு அருமையான உபதேசம் பண்ண போகிறார். பார்க்கலாம். 6வது அத்தியாயம். அது 6ष्टाध्यायः. ஸ்ரீ பிரகலாத உவாச்ச ஹோமார ஆச்சரியத் பிராஜ்ஞः धर्मान् बाहवदानिह दुर्लभं मानुषं जन्म तदपि अध्रुवमर्थदं यदा हि पुरुषस्य विष्णोः पादोपसर्पणं यदेष सर्वभूतानां प्रिय आत्मेश्वरसुहृत् सुगमैन्द्रियगं दैत्य देहयोगेन देहिनां सर्वत्र लभ्यते दैवात् यदा दुःखम् अयत्नतः तत्प्रयासो न कर्तव्यो यदि आयुर्व्ययः परम न तदा विन्तते क्षेम मुकुन्दचरणाम्बुजं तदो यदेद कुशलः क्षेमाय भयमाश्रितः शरीरं पौरुषं यावन्न बिभेत्येद पुष्कलं पुंसो वर्षदं ह्यायुस्तदत्तम चाजिदात्मनः निष्फलं यदसौ रात्र्यां छेदे अन्तं प्रापितस्तमः मुक्तस्य बाल्यकौमार्ये क्रीडतो यादि विंशतिः जरयाग्रस्तदेहस्य यात्यकल्पस्य विंशतिः दुरापुरेण कामेन मोहेन च बलीयसा शेषं गृहेषु सक्तस्य प्रमत्तस्यापि यादिः
को गृहेषु प्रमाणसक्तम् आत्मानम् अजितेन्द्रियः स्नेहभाषे दृढैर्बद्धम् उत्सहेद विमोचितं कोन्वत्त दृष्टावश्रियत् प्राणप्य अभिय ईप्सितः यं क्रीणात्यासुभिः प्रश्ने तस्करसेवको वणिके कदं प्रियाय अनुकम्पितायाः सङ्गं रहस्यं विश्रांसमन्त्राणि सुहृच्च स्नेहसितः शिशूनां कलाक्षराणाम् अनुरक्तचित्तः पुत्रान् स्मरंस्ता दुहित्रो हृदय्या प्रातुं स्वसर्वा पितरौ च दीनवन् गृहान् मनोक्त्योर परिच्छदांश्च गृहत्यश्च कुल्या पशुवृत्त्यवर्गान् त्यजेत कृतिवेहमाणः कर्माणि लोभात् अवितप्तकामः औपस्थ्यजह्यं बहुमन्यमानः कदं विरज्येत तुरन्तमोहः कुटुम्बपोषाय विजन्निचायुः न बुध्यते अर्थं विहदम प्रमत्तः सर्वत्र तावत्र यदुक्तित आत्मा निर्विद्यते न स्वकुटुम्बरामः विद्यशन्त्यापि निविष्टचेतः विद्वांसदोषं परिवित्तहर्तुः प्रेत्यः चादाप्यचितेन्द्रियस्तत् अशान्तकामः हृदे कुटुम्बे वित्तान वित्तं धनजा कुटुम्बं पुष्णान् स्वलोकाय न कल्पते वै यस्त्रीयपारक्य विभिन्नभावस्तमः प्रपत्यादि यथा विमूढः यदो न गच्छेत् क्वचकुत्रचित् वाह दिनः स्वमात्मानम् अलमः समर्थः विमोचितं कामदृशां विहारक्रीडां मृगो यन्निघडो विसर्गः अदो विदरात् परिहृत्य दैत्येषु सङ्गम विषयात्मकेषु विवेदनारायणम् आदिदेवं स मुक्तसङ्गरे ईशितो अववर्गः न ह्यच्युतं प्रणिक्यतो बह्वायसो असुरात्मजः आत्मत्वात् सर्वभूतानां सिद्धत्वादिह सर्वतः परावरेषु बोधेषु ब्रह्मस्थावरादिषु भौतिकेषु विकारेषु बोधेष्वदमहोत्सु च गुणेषु गुणसाम्य च गुणव्यधिकरे तदा एक एव परो ह्यात्मा भगवान् ईश्वरव्यः प्रत्यगात्मस्वरूपेण दृश्यरूपेण च स्वयं व्याप्यव्यापकनिर्देश्यो क्षणित्येषु अविकल्पितः केवलानुभव आनन्दस्वरूपः परमेश्वरः मायया अन्तर्हितैश्वर्ये ईयते गुणसर्गया तस्मात् सर्वेषु बोधेषु दयां कुरुत सौहृदम् आवसरं भावम् उन्मुज्य यया दुष्यत् तदोक्षजः दुष्यज तत्र किम् आलप्यम् अनन्त आद्ये किं दैर्गुणव्यधिकरादिह ये स्वसिद्धाः धर्मादय किम् अपनेन च काङ्क्षितेन सारं जशां चरणयोरुपगायतां नः धर्मात्मकामेदियो अभिहितस्त्रिवर्ग भिक्षात्रयी नयिदमौ विविधा च वार्ता मन्ये तदेतत् अखिलं निगमस्य सत्यं स्वात्मार्पणं सुहृदः परमस्य पुंसः ज्ञानं यदे तदेतत् अमलं दुर्भावमाह नारायणनरसग किल नारदाय एकान्तिनं भगवतस्तत् अकिञ्चनानम् आधारव्यन्तराजसा आप्लुतदेहिनां स्यात् श्रुतमेदन्मयः पूर्वं ज्ञानं विज्ञानसंवितं धर्मं बाहुपदं सत्यं नारदात् दर्शनात् दैत्यपुत्र उवाच प्रहृतत्वं वयं चाभिः नर्ते अन्यं विद्महे गुरुम येदप्यं गुरुपुत्राप्यं बालानामपि ईश्वरव बालस्य अन्धपरस्तस्य मदमहत्सङ्कुधरन्वयः चिन्तिन संशयं संयः स्याच्चेत् विश्रम्भकारणं श्री हरे नमः शरणु नमः गोपिका जमनस्कन गोविन्द गोविन्द आदसप्तमोऽध्यायः नारदवाच एवं दैत्यसुतः पृष्टो महाबाहुवदासुरः ववाच स्मयमानस्तान् स्मरन् मदनुभाषितं प्रहलादवाच पितरिप्रस्थिते अस्माकं तपसे बन्धराचलम् युद्धोद्यमं परम चकुरविबुधः दानवान् प्रति विभिलिगैर् अहिरिव दृष्ट्या लोहोपतापणः पापिनः पाप अभक्षिति वादिना वासवात् यः तेषाम् अधिबलोद्योगं निशम्य असुरव्यूतपः पद्यमानः सुरैर्वेदः तुत्रभः सर्वतो दिशं कालत्रपुत्रमित्राप्तान् गृहान् पशुपरिच्छदान् नावेक्षमाणस्त्वरितः सर्वे प्राणपरिप्सवः वेलुं पन्नराजशिबिरम् अमराः जयकाङ्क्षिणः इन्द्रस्तु राजमहिषिममातरमम चक्रहित् नीयमाणं वयोद्व्यक्तं रुदिम कुररिम् इव यतृच्छया आहुतस्ततः देवर्षि ततृषे पदि राहुमैनां सुरपतिः नेदुर्महस्य अनागसं मुञ्च महाभाग सदिं परपरिग्रहम् इन्द्रोवाच अस्ते अस्यः जडिरहे बीजमाविशक्यम स्वरत्वषः आस्यदं यावत् प्रसवं मोक्षः अर्थपदवीं कदः नारदवाच अयं निष्किल्बिषः साक्षान् महाभागवतो महानत्वया नः प्राप्स्यते संस्थाम् अनन्तानुचरो बलि इत्युक्तस्तं विहायेन्द्रो देवर्षिर्माणयन्वचः अनन्तप्रियभक्तीनां परिक्रम्य दिवं जयो ततो मे अदो नः मातरं ऋषिः समानीय निजाश्रमम् आस्वास्येह उच्यतां वत्से यावद्दे भर्तुरागमः दयेत्यपात्सित् देवऋषिरन्ति साप्यहुदो मया यावत्यपतिर्घोरात् तपसो न निवर्तत ऋषिं पद्यचलत् तत्र भक्त्या परमया सदि आन्ध्रपत्नी स्वगर्भस्य क्षेमाय इच्छा प्रसूदये
ऋषिकारणिकस्तस्याः प्रसादात् ऋषिः कारणिकस्तस्याः प्रादात् उभयमेश्वरः धर्मस्य तत्त्वज्ञानं च माम् अप्युत्तिष्य निर्मलं तत्त्वकालस्य दीर्घत्वात् स्थित्वान् माधुस्तिरोदते ऋषिणाम् अनुगृहीतं माम नादनाप्याजहात् स्मृतिः भवदामवे भूयान्विः यदि सत्यतदेवचः वैशारदिः सत्तदः श्रीबाणां च मे यथा जन्मात्या षडिमे भावा दृष्टा देहस्य नात्मनः बालानामेव वृक्षस्य कारणीस्मरमूर्तिनः आत्मा स्मृत्याव्ययः सुप्त एक क्षेत्रज्ञ आशयः अविक्रियस्वदव्याभगो असङ्ख्यानावृतः एतद्वादशविद्वान् आत्मनो लक्षणे परहि अहममेत्य असद्भावं देहादव मोहजं त्यजेत् स्वर्णं यदाग्रावसुधेमकरः क्षेत्रस्य योगस्तत् अभिज्ञ आप्नुयात् क्षेत्रस्य देहेषु तथा आत्मयोगे अध्यात्मवित् ब्रह्मकथिं लभेत् अष्टप्रकृतिः प्रोक्तस्त्रय एव हि तत् पुनः विकारषोडशाचार्यैः पुमान्येक समन्वयात् देहस्य सर्वसङ्कादो जगत् तस्तुरिति त्वचा अत्रैव मृत्युपुरुषो नेदि नेदित्यतत् त्यजन् अन्व्यव्यतिरेकेण विवेकेन औषधा आत्मनः सर्गस्थान समाम्नायेत् विमृशद्भिर् असत्परैः वृत्तजागरणं स्वप्नः सुषुप्तिरिति वृत्तयः ता येनैव अनुभूयन्ते यो अत्यक्षपुरुषपरः ये स्त्रीवर्गने वर्णैः पद्यस्ते बुद्धिभेदैः क्रियोद्भवैः स्वरूपम् आत्मनः बुद्ध्येत् गन्धर्वायुं इव अन्वयात् एतद्वारो हि संसारोः गुणकर्मनिबन्धनः अज्ञानमूल अवात्व अभिपुंसस्वप्न इवेश्यते तस्मात् भवद्भिः कर्तव्यं कर्मणां त्रिगुणात्मनं बीजनिर्हरणं योगः प्रवाहो परमो धियः तत्रोपायसहस्राणामयं बहोदोदितः यदेश्वरे भगवदीयो यदा येरञ्जसा रतिः गुरुशुश्रूषया भक्त्या सर्वलप्तार्पणेन च सङ्गेन साधुभक्तानाम् ईश्वर आराधनेन च श्रद्धया तत्कदायं च कीर्तनैर्गुणकर्मणां तत्पादाम्बुरुहत्याणात् तल्लिङ्गेक्षार्हणादिभिः हरिसर्वेषु बोधेषु भगवानास्ते ईश्वरः यदि बोधानि मनसा कामस्तैः साधुमानयेत् एव निर्जलषड्वर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवती यया संलभते रतिं निशम्य कर्माणि गुणान् आदुल्यान् वेद्यानि लीलादनुभिः कृतानि यदादि हर्षोत्पलकाशुगत्कदम पुरत्कण्ड उद्गायति रौदिनृत्यतिः यदा प्रहक्रस्त इव क्वचित् हसन्याक्रन्तते ध्यायति वन्तते जनम वहो स्वसन् भक्ति हरे जगत्पदे नारायणेत्य आत्ममदिर्गतत्रपः तदा पुमान्मुक्तसमस्तपन्तनस्तद्भाव अनुकृता आशयाकृतिः निर्दग्धबीजानुसयो महीयसा भक्तिप्रयोगेन समेत्यदोक्षजम् अदोक्षजालम्बं विहासुपात्मनः शरीरिणः संस्कृतिचक्रसाधनं तद्ब्रह्मनिर्वाणसुखं विदुर्बुधस्ततो भजत्वं हृदये हृदीश्वरम् अधिप्रयासो असुरबालक हरिरुपासने स्वे हृदि चित्रवत् सतः स्वस्य आत्मनः सख्यरशेषदेहि नाम सामान्यत किं ऋषियोपपादनैः रायकळत्रपशवः सुधादयोः गृहमहि कुञ्जरघोषबोधयः सर्वे अर्थकामः क्षणभङ्गुरायशः कुर्वन्ति मत्यस्य कियत् प्रियं चलः एवं हि लोकः कृतिभिः कृता अमी शयैष्णव साधुशयान् निर्मलाः तस्मात् अदृष्टसुदूषणं परम भक्तैः भजत आत्मलप्तये यदत्यत्येह कर्माणि विद्वान्मान्य सकुलनरः अरोत्यतो विपर्यासम् अमोघम विन्दते फलम सुखाय दुःखमोक्षाय संकल्प इव कर्मिणः सदा आप्नोति हया दुःखम् अनिहाय सुखाप्रदः कामन् कामयति काम्यति यदा त्वमिह पुरुषः सवैदेहस्तु पारक्यो भङ्गुरो यात्युपैति च किमहो व्यवहिता अबाध्यं तारागार धनातयः राज्यं कोशगजा मात्य वृत्त्याप्ता ममदास्पदाः किमेदे आत्मनस्तुच्छे सहदेहेन नस्वरहे अनतिरर्थसङ्काशै नित्यानन्दमहोददेः निरूप्यतामिह स्पर्धः कियान्देहप्रदो असुराः निषेकादिषु अवस्थासु क्लिश्यमाणस्य कर्मभिः कर्मण्यारभते देहेन आत्मा अनुवर्तिना कर्मभिस्तनुदेः देहमुभयं तु अविवेकतः कस्मात् अर्थाश्च कामाश्च धर्माश्च यदवाशयः भजता निहया आत्मानमनीहम हरिमेश्वरं सर्वेषामपि बोधानं हरिरात्मेश्वरप्रियः बोधिर्महद्भिः स्वकृतिः पुरदानं जीवसङ्गीतः देवासुरमनुष्य वा यक्षुरगन्धर्व एव च भजन्मुखन्तचरणं स्वस्तिमान्
स्यात् यदा वयं नालं त्वजत्वं देवत्वं ऋषित्वं वासुरात्मजः प्रीणनाय मुकुन्दस्य न वृत्तं न बहुज्ञता न दानं न दभो नेज्य न शौचं न व्रतानि च प्रियदे अमलया भक्त्या हरिरन्यत् विडम्बनं प्रियदे अमलया भक्त्या हरिरन्यत् विडम्बनम् अदो हरो भगवती भक्तिं कुरुत दानवः आत्म उपमन्येन सर्वत्र सर्वभूतात्मनीश्वरे ऐतय अक्षरक्षंसि स्त्रिय सूत्रा भजोगसः अखामृखा पावजीवः सन्तु ह्यच्युतां कथः एतावनेव लोके अस्मिन् पुंसः स्वार्थ परस्परः एकान्तभक्तिर्गोविन्ते यत् सर्वत्र तदीक्षणं श्रीहरे नमः एकान्तभक्तिर्गोविन्ते यत् सर्वत्र तदीक्षणम् एकान्तभक्तिर्गोविन्ते यत् सर्वत्र तदीक्षणं श्रीहरे नमः शरण नमः गोपिका ஜீவனஸ்மரண கோவிந்த கோவிந்த. இந்த எட்டாவது அத்தியாயத்தில் நரசிம்ம அவதாரம் அருமையான அவதாரம் அப்படியே பாராயணம் பண்ணலாம். அது அஷ்டமாத்தியாயः नारदवाच अदुदैत्य सदा सर्वे श्रुत्वः तदनुवर्णितं चक्रुः निरवध्यात्मान्नैव गुरुवाणशिक्षितम् अदाचार्य सदस्तेषां बुद्धमेघान्तं संस्थिताम् आलक्ष्य वेदस्थलिदो राक्षः आवेदयत् यतः श्रुत्वः तत् अप्रियं दैत्योदुत्सहं तनयानयं कोपावेश चलत्ततः पुत्रं हन्तमणो तदेः श्रुत्वः परुषया वाच प्रह्लादमददर्शनम् आहिक्षमाणपावेनः तिरस्येनेन चक्षुषा रक्षया वणदं तान्तं भक्ताञ्जलिम् अवस्थितम् सर्वपदाहदैवः स्वसन्न प्रकृतिस्तारुणः हे दुर्विनीतमन्दात्मन् कुलभेदकरातम स्तप्तमच्चासनोद्धूतं नेष्ये त्वात्य यमक्षयम् तस्य अस्य कम्पन्ते त्रयो लोकाः सगेश्वरः तस्य मे अभिधवन्मूढ शासनं किं बलो अत्यकाः शासनं किं बलो अध्यगाः. प्रहद्वाच न केवलं मे भवदस्य राजन न वै बलं परिशं न वै बलं बलिनम चापरेशं परे अपरे अमिहिस्तरजं कमाये ब्रह्मादयेन वशं प्रणीतः स ईश्वरकाल बभुरुक्रमो असौ ओजसः सत्त्वबलेन्द्रियात्मा स एव विश्वं परमस्वशक्तिभिः सुजत्यवतत्ति गुणत्रयेशः चह्यासुरं भावमिमं तन्मात्मनः समं मनो तत्स्व न सन्ति विद्वषः. हृदय अजितात् आत्मने उत्पदस्थितात् तत्क्षणं तस्य महत् समर्हणं तस्मिन् पुराशन्न विजित्य दुम्पद मन्यन्ते येगे स्वजिता दिशो दश चिदात्मनोज्ञस्य समस्य देहिनां स्वमोहप्रभवा कुदपरेः. हिरण्यकशिपुरुवाच व्यक्तं त्वमर्थकामासि यो आदिमात्रं विघतसे मुमुक्षूणां हि मन्दात्मन नरहस्य स्युर्विप्लवागिरः यस्त्वया मन्दवाक्योक्तो मदन्यो जगदीश्वरः क्वासो यदि स सर्वत्र कस्मात् स्तम्भेन दृश्यते न दृश्यते सोऽहं विकृत्यमाणस्य शिरकायात् हरामिदे क्व वा येद हरिस्त्वात्य यस्ते शरणमीप्सितम् एवं दुरक्तिर्मुहुरर्थयन्मृषा सुदं महाबाहवदं महासुरः गर्गम बृहुह्योत्पदितो वरासनात् स्तम्भं तदा अडा अधिबल स्वमुष्टिना तदेव तस्मिन् निरन्दो अधिभीषणो अभूव येनाण्डकडाहमस्फुटम् यं वै स्वदृष्ट्योपकदम त्वजात यः श्रुत्वः स्वतामाप्ययम् अङ्गमेणिरे स विक्रमण्डपुत्रपदेव सुरोजसा निसंय दह्रादम् अपूर्वम् अद्भुतम् अन्धसभायं न तदर्श सत्तत्पदम् वितत्र सूर्येण सुरारीयूतवाः सत्यं विदातुं निजप्रत्यभाषितं व्याप्तिं च बोधेषु अखिलेषु चात्मनः अदृश्य अत्यद्भुतं रूपमुत्वहन् स्तम्भे सभायं न मृगं न मानुषं सत्यं विदातुं निजप्रत्यभाषितं व्याप्तिं च बोधेषु अखिलेषु चात्मनः अदृश्य अत्यद्भुतं रूपमुत्वहन् स्तम्भे सभायं न मृगं न मानुषं स सत्तमेन फलित अभिपश्यन् स्तम्भस्य मत्यादनु निर्जिहानं नाय मृगो नाभि नरो विचित्रमहो विवेदन् मृगेन्द्ररूपम् मीमांसमाणस्य समुत्थिताकृतः नृसिंहरूपस्ततलम् भयानकम् प्रदप्तचामीकर चण्डलोचनं स्फुरत् सडाके सरजृम्बिताननम् करालदंशं करवालचक्रचञ्चल श्रुतान्तजिह्वं पृगुडिमुखोत्पन्नं सप्तत्वकर्णं गिरिगन्धरात्पुतव्यात्तस्य नासम् अणुवेदभीषणं दिवे स्पृशत्कायम् अदीर्घविवरं ग्रीवोरुवक्षस्थलम् अल्पम् मध्यमं चन्द्रांशुगौरच्छुरितं धनुरुहेर्विश्वभुजानीकसदं निहायुधं दुरासदं सर्वनिचेतरायुध प्रवेकवित्राविदतैत्यदानवं रागेण मे अयम हरिणोरुमायनः वदस्मृतो अनेन समुद्यतेन किम् एवं पुरमस्तप्यपदत् गदायुधो नदन् नृसिंहं ब्रदीतैत्यकुञ्जरः अलक्षिताग्नः पवित्रः पतङ्कमः यदा नृसिंहवोजसि सो असुरस्तदा न दत्तविचित्रं खलु सत्पदामणि स्वतेजसा योनु
पुरा बिभन्ते तमः तदो अभिभत्याप्य हनन् महासुरः रुषा नृसिंहं गदयोर्वेगया तं विक्रमन्तं सकतमकथातुरः महोरकं तक्षसुदो व्यदाकृहीत् स दस्य हस्तोद् गणितस्तथा सुरो क्रीडितो यत्तत् अहिर्गरुत्मतः असात्ममन्यन्ते हदो गसो अमरा च गणच्छदा भारतसर्पदिष्णिभः तं नन्यमाणो निजबीजसङ्गीतं यस्तस्तमुक्तो हुनृहरिमहासुरः पुनस्तम् आसञ्चित गर्गचर्मणि प्रकृत्यवेगेन जिदश्रमो मृदे तं शेनवेगम सदचन्द्रवत्नभिः चरन्तं मच्चित्रम् उपद्यतो हरिः उत्पाट्टहासम करम् स्मणोल्पणं निमिलितक्षं चक्रुः महाजभः वैश्वकस्परन्तं ग्रहणादरं हरिव्यालो यदा आगमकुलिसाक्षतत्वचं पाद्योरावत्य अदारललिह नगर् यदा किं गरुडो महाविषम संरम्भ दुष्प्रेक्ष्य हराळलोचनो व्यात्ताननान्तं बलहन्नस्पजिह्वया आशुक्लवाक्तारुणकेशराननो यदान्त्रमालिं दिपहत्यया हरिः नवां उरत्पाडितहृत्सरोरुहम विसृज्य तस्यान् चरानुदायुधान् अहन समन्तान्नः शस्त्रपाष्णिभिः द्वदण्डयुधः अणुपदान् सहर्षः सडापतोदा जलदः परापतन् ग्रहश्च तद्दृष्टिविमुष्टरोचिषः अम्बोदय श्वासहदा विशिक्षुभुः निह्रातवेद दिगिबा विचिकृषुः तस्तत् षडोक्षिप्तविमान सङ्गुला प्रोत्सर्पदस्माच्च पदादिपीडित शैलासमुत्पेतरमुष्य दंहस तद्देजस कमखगवोन्न रेजिरे तदः सभायाम् उपविष्टमुत्तमेः नृपासने सम्प्रदते संविभमम् अलक्षितैत्वैरदं मत्यमर्षणं प्रचण्डवक्त्रं न बभाज कश्चन निशम्यलोहत्रयम् अस्तगद्वरं तमादिदैत्यं हरिणा हदं हृदे निशम्यलोहत्रयम् अस्तगद्वरं तमादिदैत्यं हरिणा हदं हृदे रहस्य वेगोत् कलिदानना मुहुः प्रसूनवशेत् अवृषः सुरस्त्रियः तदा विमाना बलिभिर्नभस्थलं कृतदृक्षदं सङ्कुलमासनाहिनाम् सुरानख तुन्दुभय अधचक्तिरे गन्धर्वमुख्या नन्ददुर्जकुस्त्रियः तत्रोपवृज्य विपुतः ब्रह्मेन्द्र गिरिशादयः ऋषयपितरसित्ता विद्याधरमहोरगः ऋमणभ प्रजनं पतिः अप्सरचारणाः यक्षाकिम्पुरुषास्तादवेदालः सिद्धकिन्नराः दे विष्णुपार्षदः सर्वे शृणन्तकुमुदातयः मुद्निबत्ताञ्जलिबुडा आसीनम ते प्रदेजसम ईडिरे नर्षातुलं नादिदूरचराक् पृथक् ब्रह्मवाच नदोऽस्म्यानन्ताय दुरन्तशक्तिये विचित्रवीर्याय पवित्रकर्मणे विश्वस्य सर्गस्थितिः संयमानुगुणैः स्फलेरयात् सन्ततदे अव्ययात्मने श्रीरुद्रवाच कोपकाले युहान्तस्ते हदो अयम् असुरो अल्पगः तत्सुतमं प्राह्युपसृतं भक्तं ते भक्तवत्सल इन्द्रवाच प्रत्यानीता परमभवदः त्रायदन्न स्वभागा दैत्याक्रान्तं हृदयकमलं तत्कृतं प्रत्यबोधि कालग्रस्तं कियदिदमहो नादशुश्रूषतं ते मुक्तिस्तेषं न हि बहुमता नारसिंह अपरिः किम् ऋषिवचः त्वं नस्तव परममात् यदात्मतेजो येनेदम् आदिपुरुषात्मकदम ससर्ज तत् विप्रदुक्तम् अमुनात्य शरण्यबाल रक्षागृहीतवपुषा पुनरन्वदमंस्ताः पितरवूचुः शात्राणिनो आदिबुभुजे प्रसवं तनूजे तत्राणि तीर्थ समये अभिवत् तिराम्बु तसोदरान् नखविदीर्न वपात् य आर्षत् तस्मै नमो नृहरये अखिलधर्मगोप्त्रे सितावचो योनो गतिं योगसिद्धिम् अहर्षित् योगदभो बलेन नानादर्पं तं निर्ददार तस्मै तुभ्यं प्रणदास्मो नृसिंह विद्याधरावचो विद्यां पृथक्धारणया अनुरक्तां निषेधत् अग्न्यो बलवीर्यतृप्तः सयेन संख्ये पशुपतहतस्तं मायन् नृसिंह प्रणतस्म नित्यं नागवचो येन भावेन रत्तानि स्त्रीरत्तानि हृतानि नः तत्पक्षपाठनेन आसाम तत्तानन्द नमस्तुते मणवोचो मणवो वयं तपः निदेशकारिणो दिदिजेन देवः परिबोधसेतवः पवता खल स उपसंहृत प्रभुः करवामध्ये किम् अनुसादि किं करान्य प्रजापतिवचुः प्रजे स वयं ते परेश अभिसृष्टा न येन प्रजा वै सुजामो निषित्ताः
स एष त्वयः भिन्नवक्षान् सेदे जगन्मङ्गलम सत्त्वमूर्ते अवतारः कन्द्रौचुः वयं विबोधे नरनाट्यकायका येनात्मसात् विद्यपलोजसा कृतः स एष निधो पपदः दशामिमां किमुत्पदस्थः कुशलाय कल्पते चारणवचुः हरे दवाङ्घ्रिपङ्कजं मम अववर्गमाश्रितः यदेश साधु हर्षयस्त्वया सुरः समाविदः रक्षावचुः वयम् अनुचरं मुख्याः कर्मभिस्ते मनुज्ञैस्त इद सुदेन प्रापिता बाहुगत्वं सदु जनपरितापं तत्पदं जानता ते नरहर उपनीत पञ्चतां पञ्चविंश किंपुरुषावचुः वयं किंपुरुषास्त्वं तो महापुरुष ईश्वरः अयं कुपुरुषो नष्टो दिक्कृत साधुभिर्यदा वैतालिकावचुः सभासु सत्रेषु तवामलं यशो गीत्वा सवर्यं महतिं तपामहे यस्तं विनैषीत् वृषमेष दुर्जनः दृष्ट्या हदस्ते भगवन् यदा आमयः किन्नरावचुः अयमेष किन्नराणादवाणुका विधिजयन विष्टिम् अमुनानुकारिताः भवदहरेश विष्णु अवसादितो नरसिंहनाथ व्यपवाय नो पप विष्णुपासुतवचुः अत्य दत्तहरिणररूपम् अद्भुतं दे दृष्टं न शरणद सर्वलोकशर्म सो अयन्ते विधिकर एष विप्रसप्तस्येदं नेतनम् अनुग्रहाय विद्मः श्रीहरे नमः शर्मश्री नमः इति श्रीमद्भागवते महावर्णपारमस्य संहितायां सप्तमस्कन्धे प्रहलादचरिते तैत्तराजवदे नृसिंहस्तवो नाम अष्टमोऽध्यायः श्रीहरे नमः शर्मश्री नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द अथ नवमोऽध्यायः नारदवाच नारायण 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 नरसिंह भगवान की जय लक्ष्मी नरसिंह भगवान की जय प्रहलाद नरसिंह भगवान की जय राम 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 अथ नवमोऽध्यायः इதில் அருமையான பிரகலாத் ஸ்துதி பார்க்கலாம் नारदवाच एवं स्वरादय सर्वे ब्रह्मरुद्रपुरस्सरः नोपैतुम् असगन्नमन्यो सम्भ्रमं सदुरासदं साक्षात् श्रीप्रेषिता देवे दृष्ट्वा तन्महतत्पदम् अदृष्टाश्रुतपूर्वत्वात् अदृष्टाश्रुतपूर्वत्वात् सा नोपेयाय शङ्किता प्रह्लादं प्रार्थयामास ब्रह्मावस्थितमन्तिके तादप्रसमयो बिभेहि स्वभित्रे गोपितं प्रभुम् अदिति सनगे राजन महाभागवतार्भकः उपेत्य गोपिकायेन ननाम वितृताञ्जलिः स्वपादमूले भजितं तमर्पकम विलोक्य देव कृपया परिप्लुतः उत्थाप्य तच्छिष्ण्या ददातु कराम्बुजं कालाहि वित्रस्तदीयं कृता वयं स तत्करस्पर्शदुदाखिलाशुभः सपत्यभिव्यक्तपरात्मदर्शनः तत्पादपद्मं हृदि निर्वदो तदोः हृष्यतनुः कृण्णहृताचुलोचनः अस्तशीर्ति हरिम् एकाग्रमनसा सुसमाहितः प्रेमकत्कर्या वाचा तन्यस्ते हृदयक्षणः श्रीप्रह्लाद उवाच श्रीप्रह्लाद उवाच ब्रह्मादय सुरगणा मुनियो अत श्रीप्रह्लाद उवाच प्रह्लाद उवाचன்னு சொல்லலாம் இல்லை ஸ்ரீप्रह्लाद उवाच சொல்லலாம் श्रीप्रह्लाद उवाच ब्रह्मादय सुरगणा मुनियो अदसित्ताः सत्त्वैकदानमदियो वचसां प्रभाहृहि नारादिदं पुरुगुणैरधुनापि पिप्रुः किं दोष्टमर्हति समे हरिरुग्रजादेः मञ्जेतनापि जनरूपदवसुजौजस्तेजप्रभाव बलपौरुषबुद्धियोगः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्यदुदोष भगवान् कजयूदवाय विप्रद्विषद्गुणायुधात् अरविन्दनाभपादारविन्दविमुखात् स्ववचं वरिष्ठं मन्ये तदर्पितमनो वचने हि दात्त प्राणं पुनादि सकुलं नदुभूरिमाणः नैवात्मनप्रपरयं निजलाभपूर्णमाणं जनात् अविदुषः करुणो प्रणीते यत् जनो भगवते विदधीत मानम दक्षात्मने प्रतिमुखस्य यदा मुखश्रीः तस्मादहं विगतविक्लव ईश्वरस्य सर्वात्मना महि गृणामि यदा मनीषं ये च अजयः गुणविसर्ग अनुप्रविष्टो येन हि पुमान् अनुवर्णितेन सर्वे क्षमे विधिकरास्तव सत्त्वदाम्नो ब्रह्मादयो अयमिवेश न चोत्विजन्तः क्षेमाय बोधि औदात्मा सुखाय शास्य विक्रीडितं भगवतो रुचिरापदारः तद्यश्च अन्यमसरश्च हतस्त्वयात्य मोदेद सादर अभिवृच्छिक सर्वहत्या लोकस्य निवृत्तिमिदां प्रदीयन्ति सर्वे रूपं नृसिंहकपयाय नराः स्मरन्ति नाहं बिभेमि अजितदे अधिभयानकास्त्य जिह्वाकनेत्रप्रकृतिरवसोक्रदंशात् आन्ध्रशतजकेशर सङ्गुकर्णादिनिक्रादभीतदिगिपात् अरिभिन्यहाक्रात् त्रस्तास्म्यहं कृपणवत्सरदुत्सहोग्रसंसारचक्रकथनात् ग्रसदं प्रणीतः
बत्त स्वकर्मभिर्वसत्तमदे अंग्रिमूलम प्रेदो अभवर्क शरणम हवयसे कदानु यस्मात् प्रिया प्रिय वियोग सयोग जन्म शोककृण सकलयोनिषु दह्यमाणः दुःखौषधं तदपि दुःखमदत्याहं भूमन् प्रमामि वदमे दवदास्य योगं सोऽहं प्रियस्य सुहृदस्वरदेवदाय लीला कदास्तव नृसिंहविरिञ्चगीतः अञ्जस्थितर्मि अनुगृणन गुणभिप्रमुक्तो दुर्गानिधे पदयुहारय हंससङ्गः बालस्य नेहशरणं पितरौ नृसिंहनाथस्य चागदम् उदन्वदि मञ्चदो उदन्वदिं मञ्चदो नौः तप्तस्य तत्तद्विदिज्य इहाञ्जस्यष्टस्तावत् विभो तनुप्रदं तत्त्वपेक्षितानां यस्मिन् यदि येन च यस्य यस्मात् यस्मै यदा यदुत यस्त्वपरः परो वा भाव करोति विकरोति पृथक्स्वभावः संयोजितस्ततहिलम भवद स्वरूपम माया मन स्वजति कर्म मह्यम बलि यः कारेण चोदित गुणानुभवमदेन पुंसः छन्दोमयं यत् अजयार्पितं षोडसारं संसारचक्रमज को अधितरेत् त्वदन्यः सत्त्वं हि नित्यविजितात्मगुण स्वदाम्नः कालो वशीकृतं विसृज्य विसर्गशक्तिः चक्रे विशिष्टम् अजयस्वर षोडसारे निष्पीड्यमाणम् उपगर्ष विभो प्रपन्नम् दृष्टा मया दिवि विभोः अखिलदृष्ट्यबाणम् आयुष्यो विभव इच्छति याञ्छनो अयं यो अस्मत्पितुः कुपितः स विचुम्बितप्रू विस्फुर्जितेन तुलिता सदुदे निरस्तः तस्मात् अमुस्ततनुप्रदाम् अहम् आशिषो न्य आयुष्यं विभवमैन्द्रियमा विरिञ्चात् नेच्छामि ते विलुलितान् उरुविक्रमेण कालात्मनोपणगे मां निजप्रत्यभास्वम् पुत्राशिषः श्रुतिसुखा मृतदृष्टिरूपाः वेदं कलेपरमशेषकुजां विरोहः निर्विद्यते न दुरजनः यतवीदि विद्वान् कामानलं मतलभिः समयन् दुराबभैः क्वाहं रजप्रभव ईशतमो अधिके अस्मिन् जातसुरेतरकुले क्व दपाणुकम्बा न ब्रह्मणो न दुर्भवस्य न वै रमाः जन्मे अर्पितसरसि पद्मकरप्रसादः नैषा परापरमतिर्भवदो न स्यात् जन्तोर्यदा आत्मसुहृदो जगतस्तदापि संसेवया सुरधरोरिवदे प्रसाद सुरधरोरिवदे प्रसाद सेवानुरूपमुतियो न परावरत्वम् एवं जनमं निपतितम प्रभवाहि कोभिः कामापि काममणुयः प्रबदन् प्रसङ्गात् तत्त्वा आत्मसात् सुरशिना भगवन् गृहीतसोऽहं कथं न विसृजे नवभृत्यसेवां मत्प्राणरक्षणम् अनन्तं पितुर्वधश्च मन्ये स्वभृत्य ऋषिवाक्यमृदमभिधातुं कर्तुं प्रकृत्य यदवोच्यत् असत्ये विदित्सु स्वां ईश्वरो मदपरो अवदुःखं हरामि गर्गं प्रकृत्य यत् अवोचत् असत् विदित्सु स्वाम् ईश्वरो मत् अपरो अवदुःखं हरामि एकस्त्वमेव जगदेतमुष्य यत् त्वम् आत्यन्तयो पदकवस्य मध्यतश्च स्वस्वागुणव्यधिकरम निजमाययेदम नाने बधैरापसितस्तद् अनुप्रविष्टः त्वम्बा इदम सदसदेश भवंस्ततो अन्यः माया तथा यदात्मपरबुद्धिरियमस्यपार्ता यस्य जन्मनिधनमस्य दिरीक्षणं च तत्वै तदेव पशुकालवदष्टिदर्वोः न्यस्येदमात्मनि जगत्ते प्रलयाम्बुमध्ये शेषात्मना निजसुखानुभवो निरीहक योगेन मिलितदृक् आत्मनिवेद नित्र स्तुर्य स्तुतो नदुतमो न गुणांश युङ्क्षे तस्यैव देवपरिदं निजकालशक्त्या संचोदित प्रकृतिधर्मण आत्मगूढम् अम्बस्य अनन्तशयनात् विरमत् समाधिर्नाभिरभूत् स्वगणिकापडं वन् अहाब्जं तत्सम्भवः कविरदो अन्यत् अपश्यमानस्त्वां बीजमात्मनि तदम स्वबहिर्विचिन्त्य नाविन्दतप्तसदमत्सु निमज्जमानो जाद्याङ्गुरिः कदमुहोपलभेद बीजं सत्त्वात्मयोनि इद स तु आत्मयोनिरधिविस्मित आस्थितो अब्जं कारिणे तीव्रतपसा परिशुद्धभावः त्वामात्मनेश भवन्तमिवादिसूक्ष्मं बोधयन्त्र्याशयमये विदतं तदर्श एवं सहस्रवदनाङ्घ्रि शिरकरोरुनासास्य कर्णनयन अभरण आयुधाट्यं मायामयं सदुपलक्षितं सन्निवेशं दृष्ट्वा महापुरुषमापमुदं विरिञ्चः तस्मै भवान् हयशिरस्तनुवं च विप्रते वेदतृहा अधिबलव मधुभेदवाक्यौ हत्वा आणयच स्वधिगणांस्तु रजस्तमश्च सत्त्वं तपप्रियतमं धनुमामणन्ति
एतं दुदिर् यक ऋषिदेव जशापतारे लोहन विभा वयसि हंसि जगत्प्रदीपान् सर्वं महापुरुषपासि युगान् वृत्तम चन्न कलहो यदभवसत्र युगो अदसत्वं नैदन् मनस्तव कदामु कदासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टमसादितीव्रम कामातुरं हर्षशोकपयेषणार्थं तस्मिन् कथं तप कदिमे विमृशामि दीनः यह्वै गतो अच्युतविकर्षति तमावितृप्ता शिष्णो अन्यतस्त्वकुतरं श्रवणं कुतश्चित् ग्राणो अन्यतश्चपलतृक् क्वचित् कर्मशक्ति बह्व्या सपत्न्य इव गेहपतिं रुणन्ति एवं सुकर्मफलितं भववैतरण्याम् अन्योन्यं जन्म वर्णासन वेदभेदम पश्यञ्चलम स्वपर विग्रहम् अपवैरमैत्रम् अन्तेति पारचर प्रबृहि मूढमध्ये पण्वत्रते अखिलगुरः भगवन् प्रकाश उत्तारणे अस्य भवसम्भवलोभहेतुः मूढेषु वै महदानुग्रह आर्तबन्धो किं तेन दे प्रियजनान् असुरसे किं तेन दे प्रियजनान् अनुसेवतां नः नैव त्यजे परदुरत्यज वैतरण्यास्तत्गायनं महामृदम् अग्नचित्तः स्वचे तदो विमुखचेतस इन्द्रियार्थमाया सुखाय वरमुत्पहदो विमूढान् प्रायेण देवमुनयः स्वविमुक्तिकामः मौनं चरन्ति भजनेन परात्तनिष्ठः नैतान् विहाय कृपणान् विमुक्ष येहो नान्यं त्वदस्ति चरणम् अप्रमदो अणुपश्ये यन्मैथुनादिगधमेदि सुखं हि दुच्छं कण्डूयनेन हरयोरिव दुःखदुःखम तृप्यन्ति नेह कृपणात् बहुदुःखपाचः कण्डूदिवन्मनसिजम विषहेदधीरः मौनव्रतसततपः अध्ययन स्वधर्म आख्यारहो जप समाधय आभवर्त्याः प्राय परमपुरुषते भजितेन्द्रियाणाम वार्ता भवञ्च्युतनता वातृदो दाम्बिकाणाम लोभे इमे सदसति दपद्वेदसृष्टे वेदाङ्गुरा विपन्न चान्यत् अरूपकस्य युक्ता समक्षमुपयत्र विचिन्वदे त्वां योगेन भक्तिदारुष नान्यतः स्यात् त्वं वायुरग्निर् अवनिर्वेदम्बुमात्रः प्राणिन्द्रियाणि हृदयम चितनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यस्तदस्त्यभि मनोवचसा निरुक्तं नैते गुणा न गुणिनः महदातयोग्ये सर्वे मनप्रभृतयः सगदेवमत्यः आत्यन्तवन्तवरुकाय विदन्ति हि त्वाम् एवं विमृश्य सुधियो विरमन्ति शब्दात् तद् अर्हतमतम नमः स्तुतिकर्मभोजः कर्मस्मृतिश्चरणयोः श्रवणं कदायां संसेवया त्वयि विनेद षडङ्कया किं भक्तिं जनः परमहंस कदौ लभेद नारदवाच एतावत् वर्णितगुणो भक्त्या भक्तेर्गुणः प्रह्लादं प्रणतं प्रेतो यदमञ्जुरभाषत श्रीभगवानुवाच प्रह्लादपत्रपत्रन्ते प्रीतोऽहमदे असुरोत्तम श्रीभगवानुवाच प्रह्लादपत्रपत्रन्ते प्रीतोऽहं दे असुरोत्तम परं वृणीषु अभिमतं कामपूर अस्म्यहं नृणाम माम् अप्रणीत आयुष्मन्न दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तुरात्मानं तत्त्वमर्हति हि प्रीणन्ति ह्यद मां देहः सर्वभावेन साधवः श्रेयस्कामा महाभागाः सर्वासमाशिषं प्रतिम एवं प्रलोप्यमाण अभिः परिर्लोकप्रलोभनैः एकान्तित्वात् भगवतिः नैचत् तान् असुरोत्तमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां सप्तमस्कन्धे प्रह्लादचरिते भगवत्स्तवो नाम नवमोऽध्यायः श्रीहरे नमः शरणं गोपिका जीवनस्मरण गोविन्द गोविन्द जय जानकान्तस्मरण जय जय राम लक्ष्मी नरसिंह भगवान की जय प्रह्लाद नरसिंह भगवान की जय राम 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 श्री लक्ष्मी नारायण भगवान की जय नारायण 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 लक्ष्मी नारायण प्रह्लाद नारायण जय जानकान्तस्मरण जय जय राम राम आंजनेय स्वामी की जय अथ दशमोऽध्यायः नारदवाच भक्तियोगस्य तत् सर्वम् अन्तरायदयार्भकः मन्यमानो ऋषिकेशमस्मयमाणमुवाचः प्रह्लादवाच मामं प्रलोभ्य प्रह्लादवाच मामं प्रलोभयो उद्बुद्ध्य आसक्तं कामेषु दैर्परैः तत्सङ्गभेदो निर्विन्नः मुमुक्षस्त्वाम् उपासितः प्रत्यलक्षणजिज्ञासुर्भक्तं कामे स्वचोदयत् भवान् संसारबीजेषु हृदयग्रन्थिषु प्रभुः नान्यतः दे अखिलगुरोः गडेद करणात्मनः यस्ताशिष आसस्ते न स कृत्य सवै मणिक् आशासानो न वे वृत्त्यः स्वामिन्याशिष आत्मनः न स्वामि वृत्त्यवः स्वाम्यमिच्छन् यो राधे चाशिषः अहं तु कामस्तद्भक्तस्त्वं च स्वाम्यानावाश्रयः नान्यदेहावयोरर्थः राजसेवकयोरिव
यदि राशिष मे कामान् वरस्त्वं वरदर्शभः कामानं हृत्य संरोहम् भवदस्तु वृणीवरम् इति इन्द्रियाणि मनोप्राणः आत्मः धर्मत्रिर्मतिः हरिस्त्रीस्तेजः स्मृतिः सत्यं यस्य नश्यन्ति जन्मना यमुञ्चते यदा कामन्मान मनसि स्थितान् तर्ह्येव पुण्डरीकाक्ष बहुत्वाय कल्पते नमो भगवते दुभ्यम पुरुषाय महात्मने हरये अद्भुतसिंहाय ब्रह्मणे परमात्मने ऋषिमुवाच नैकान्तनो मे मयि जात्विहाशिष आशासदे अमूत्रचये भवद्विदः मन्वन्तरं वेद तत्र तैतेश्वराणम अणुपुंक्ष्व भोगान् कदा मदीय जुषमाण प्रियास्त्वम् आवेश्य मामात्मनि शब्दमेकम सन्तमेकम सर्वेषु भूतेषु अधियज्ञं विषम यजस्वभो योगेन च कर्म किन्वन् भोगेन पुण्यं कुशलेन पापं कलेवरं कालजपेन हित्वा कीर्तिं विशुद्धां सर्वलोकगीतां विदाय मामेष्यसि मुक्तवन्तः एतत् कीर्तयन्मह्यमत्वया त्वया गीतमिदं नरः त्वां च मां च स्मरन् काले कर्मबन्धात् प्रमुच्यते प्रहलादवाच वरं वरय एतत्ते परदेशान् महेश्वर यत्तनिन्तत् इदा मे त्वाम् अवित्वां स्तेज ऐश्वरं वित्तामशासय साक्षात् सर्वलोकगुरुं प्रभुं प्रातुर्हेदे मृषा दृष्टिस्त्वद्भक्ते मयि चाघवान् तस्मात् पिता मे पूयेद दुरन्तात् दुस्तरात् तहात् बोधस्ते अभङ्गसन्दुष्टस्तदा प्रवणवत्सल श्रीभगवानुवाच निस्त्रीशब्दभिः पिता बोध पितृभिः सगदे अणग यत्साधो यास्के गृहे जादो भवान् वै कुलभावनः यत्र यत्र च मद्भक्तः प्रशान्तः समदर्शिनः साधव समुदोदाचारास्ते पूयन्त्यपि कीकडाः सर्वात्मना न हिंसन्ति बोधकामेषु किञ्चन उच्चावचेषु तैत्येन्द्र मद्भावेन गतस्पृहः भवन्ति पुरुषालोके मद्भक्तास्त्वाम् अनुव्रताः भवान् मे खलु भक्तानां सर्वेषां प्रतिरूपतृक् भक्त चक्रवर्ती सर्वेषां प्रतिरूपतृक् भक्तர்களுக்கு உதாரணமாக இருப்பாய் என்று भवान् मे खलु भक्तानां सर्वेषां प्रतिरूपतृक् कुरुत्वं भेदखाद्यानि पितुबोधस्य सर्वशः आदङ्गस्पर्शनेनाङ्ग लोकान् यास्यति सुप्रजः पित्र्यं च स्थानमादिष्ट एतक्तं ब्रह्मवादिभिः मय्यावेश्य मनस्ताद कुरु कर्माणि मत्परः नारदवाच प्रह्लादो अभि तदा चक्रे पितुर्यत्साम्प्रायिकं यदा अह भगवान् राजन् अभिषिक्तो यजोत्तमिः प्रसादसुमुखं दृष्ट्वा ब्रह्मा हरिं स्तुत्वा वाक्भिः पवित्राभिः स्प्राह देवादिभिर्वृतः ब्रह्मवाच देवदेवाखिलाध्यक्षबोधभावनपूर्वज दृष्ट्यादे निहतपावो लोकसन्तापणोऽसुरः यो अशुभलप्तवरो मत्तो न बत्यो मम सृष्टिभिः तवो योगबलोन्नतः समस्त निगमानहन् दृष्ट्यास्य तनयः साधुर्महाबाहुपदार्भकः त्वया विमोचितः मृत्योर्दृष्ट्यात्वं समिदो अधुना एतद्बभुस्ते भगवन् ध्यायतः प्रयतात्मनः सर्वदोगोप्तसन्त्रासन् मृत्योरपि जिगांसतः नृसिंह उवाच मयैवं वरो शरणमध्ये प्रदेय पद्मसम्भवः वर क्रूरनिसर्गाणाम् अहीनाम् अमृतं यदा नारदवाच यत्यक्त्वा भगवन् राजंसि तत्रैव अन्तर्तते हरिः अदृश्य सर्वभूतानां भोजत परमेष्ठिनः ततः सम्भोज्य सरसः भवन्ते परमेष्ठिनम् भवं प्रजापतिं देवान् प्रह्लादः भगवत्कलः तद काव्यादिभिः सात्वमणिभिः कमलासनः दैत्यानां दानवानां च प्रह्लादम् अहरोत् पदिनन्त्य ततो देवः प्रयुज्यः परमाशिषः स्वधामानि ययुः राजन् ब्रह्माद्या प्रतिपूजितः एवं द्वौपार्षदौ विष्णुः पुत्रत्वं प्रापितौ तिथिः हृदि स्थितेन हरिणः वैरवावेन दौत्हदौ पुनश्च विप्रसावेन राक्षसौ दौ बभूवधुः कुम्भकर्णदशग्रीवौ हदौ दौ रामविक्रमिः शयानयुधे निर्भिन्न हृद्यौ रामसायिकैः तच्चतः जहदुर्देहं यदः प्राक्तनजन्मनि ताविहाद पुनर्जातौ शिशुपालखरुषजौ हरो वैराणवन्तेन पश्यतस्ते समीयधो येन पूर्वकृतं यत्तत् राजान कृष्णपैरिणः जहस्त्वन्ते हतात्मनः क्रीडपेशस्कृतो यदा भगवतो भक्त्या परमयापिता नृपश्चैत्यादयः सात्यं हरिस्तच्चिन्तयाद् ह्ययुः आज्ञातं सर्वमेतद्युद्धे यन्मां तम परिपृष्टवान् तमकोशसुतादीनः हरे सात्यम् अभिदिशाम एष ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतार कदा पुण्या वदो यत्रादिदैत्ययोः प्रह्लादस्य अनुचरितं महाभागवतस्य च भक्तिज्ञानं विरक्तश्च यादात्म्यं चास्य वै हरेः सर्गस्य अप्ययेशस्य गुणकर्माणुवर्णनम् अरावरेषं स्थानानाम्
हारेण व्यत्ययो महान् धर्मबाहवदानं च भगवान्येन गम्यते आख्यान अस्मन् समं नादम् आध्यात्मिकम् अशेषतः एतत् पुण्यमाख्यानं यत् पुण्यमाख्यानं विष्णुर्वीर्योपबृंहितं कीर्तयत् सत्यया श्रुत्वा कर्मपाशे विमुच्यते एतत् ये आदिपुरुषस्य मृगेन्द्रलीलं तैतेन्द्रयूथवदं प्रयुतक् पठेत् तैतात्मजा च सदां प्रवरस्य पुण्यं श्रुत्वानुभावम् अहुदो वयं येदि लोकं योऽयं त्रिलोके पदभूरिभागः लोकं पुराण मुनयो अभियन्ते येषां गृहान् आवसदीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं सवा अयं ब्रह्म महद्विमृक्यं कैवल्य निर्वाण सुखानुभूतिः प्रिय सुहृत्व खलु माधुरेयः आत्मा अर्हणीयो इति कृत् गुरुश्च न यस्य साक्षात् भवत्मजादिभिः रूपं धिया वस्तुतयोपवर्णितं मौनेन भक्त्योपसमेन पूजितः प्रसिद्धतां येष सात्पदां पदिः स एष भगवान् राजन् व्यतनोत् विहितं यशः पुरारुद्रस्य देवस्य मयेन अनन्तमायिना राजवाच कस्मिन् कर्मणि देवस्य मयो अहं जगदीशुदुः यदा चोपचिता गतिः कृष्णेन अनेन गत्यतां राजवाच निर्जता असुरः देवदेत्यनेन उपब्रह्मितैः मायिनां परमाचार्यं मयं शरणम् आयुयुः स निर्माय पुरस्तस्व हैमीम् औप्यायसीर्विभुः दुर्लक्ष्यापाय संयोगः दुर्वितर्क्य परीक्षतः दाभिस्तेः असुरसेनाविन्यो लोकांश्रेण स्मरन्तनाशयान् चक्रुः पूर्ववैरम् अलक्षितः ततस्ते स्मरा लोकः उवासे चेश्वरं विभो त्राहि नस्तापकान्देव विनष्टं स्त्रीपुरालयैः आदानगृह्य भगवान् मा वैष्टेदि सुरान् विभुः सरं धनुषि सन्ताय पुरस्वस्त्रं यमुञ्चत तदा अग्निवर्णाहिषवः उद्भेदः सूर्यमण्डलात् गिरः मयूखसन्दोः न दृश्यन्त पुरो यतः नयस्पुष्टाभ्यसवः सर्वे निपेदः स्म पुरौगसः दान आनीय महायोगी मह्यः कोबरसे अक्षिपत् सित्तामृतरसस्पृष्टा वज्रसार महोजसः उत्तस्त्रिमेकदर्णा वैत्यदा एव वह्नयः द्विलोक्यः वक्नसङ्कल्पं विमानस्कम वृषत्पजम तदायं भगवान् विष्णुस्तत्रोपायम् अकल्पयत् वत्स आसीत् तथा ब्रह्मा स्वयं विष्णुरयं हि गौः प्रवेश्य त्रिपुरं कार्हे रसकोपामृतं बभुव दे असुराह्यपि पश्यन्तन्न निषेधन्न विमोहिताः तद्विज्ञाय महायोगी रसपाडान्निदं जगौ स्वयं विशोकशोकात्तान् स्मरन् दैव गतिमुच्यतां देवासुरो नरो अन्यवा अन्यस्मरो अस्तिः कञ्चन कश्चन आत्मनान्यस्य वा दैवेन अबोहितं तयोः अदासो शक्तिभिः स्वाभिः शम्भो प्राथनिकं यदात् धर्मज्ञानविरक्तिवृत्ति तपो विद्या क्रियादिभिः रथं सोदं त्वचं वाहन् धनुर्वर्म शरादि यत् सन्नत्तरथमास्ताय शरं धनुरुपादते शरं धनुषि सन्ताय मुहूर्ते अभिजितेश्वरः अदाह देन दुर्वैद्य हरो अध त्रिपुरो नृप देवितुन्दभयो नेतृविमानशतसङ्कुलाः देवस्य पितृसत्येषा जयेदिः कुसुमोत्परैः अवागिरञ्जहुर्हष्ट नन्दतच्चाप्सरो गणः एवं दत्त्वा पुरस्तस्व भगवान् पुरः नृप ब्रह्मादिभिः स्तूयमानस्पदाम प्रत्यपद्यत एवं विधान्यस्य हरे स्वमायः विडम्बमानस्य तुलोकमात्मनः वीर्याणि गीतान्य ऋषिभिर्जगद्गुरोर्लोहन् पुनान् अन्यपरं वदामि किम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे त्रिपुरविजयो नाम दशमोऽध्यायः श्रीहरे नमः शरणं नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द இதோட நரசிம்மாவதாரம் முடிஞ்சது. அப்புறம் சதாச்சார நிர்ணயம் 4 அத்தியாயங்களில் சதாச்சார நிர்ணயம் சொல்கிறார். சதாச்சார நிர்ணயம் பாராயணம். राम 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 श्री नरसिंह भगवान की जय, श्री लक्ष्मी नरसिंह भगवान की जय, प्रहलाद नरसिंह भगवान की जय. राम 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 राम. श्री हरे नमः, श्री हरे नमः, श्री हरे नमः. गोपिका जीवनस्मरणं गोविन्द गोविन्द. अध एकदशाध्यायः. श्रीशुकोवाच श्रुत्वैहितं साधु सभासभाजितं महत्तमाक्रण्य
गुरुक्रमात्मनः युधिष्ठिरो दैत्यपदेर्मुदा यतः प्रपृच्छ भूयस्तनियम स्वयंभुवः युधिष्ठिरोवाच भगवन् शोधमिच्छामि नृणां धर्मं सनातनं वर्णाश्रमाचारयुधं यद् पुमान् विन्दते परं भवान् प्रजापते साक्षात् आत्मजः परमेष्ठिनः सुदानां सम्मदो ब्रह्मस्तवो योगं समाधिभिः नारायण पराभिप्र धर्मं गुह्यं परं पितुः करुणः साधवः शान्तस्तत्पिता तद्विदा न तदा परे नारदोवाच नत्वा भगवते अजाय लोकानां धर्महेतवे वक्षे सनातनं धर्मं नारायणं मुखाच्छुतं यो आवधिर्यात्मो अंशेन दाक्षायण्यां तु धर्मतः लोकानां स्वस्तये अद्यस्ते दवो भद्रिकाश्रमे धर्ममूलं हि भगवान् सर्वदेवमयो हरिः स्मृतं च तत्पिदं राजन्येन चात्मा प्रसीदति सत्यं दयादवः शौचं तितिक्षेक्षा समोदमः अहिंसा ब्रह्मचर्यं च त्यागः स्वाध्याय आजवं सन्दोष समकृत सेवा ग्राम्ये हो वरम शनैः नृणां विवर्जये हेक्षा मौनमात्मविमर्शनम् अन्नात्यादे संविभागः बोधेभ्यश्च यदार्थतः देश आत्मदेवता बुद्धिः सदरं दृशु पाण्डवं श्रवणं कीर्तनं चास्य स्मरणं महदं गदेः सेवेज्य दास्यम सख्यम आत्मसमर्पणम ऋणामयं परो धर्मः सर्वेषां समुदाहृतः त्रिंशं लक्षणवान् राजन् सर्वात्मजेन दुष्यति संस्कार यत् अविच्छिन्नः स तिजो अजो जगातयम् इज्जा अत्येन दानानि हि विहितानि त्रिषण्मणाम् जन्म कर्म पदा दानमत्क्रियाश्चाश्रमचोदिताः अध्ययनादीनि षडन् यस्य अप्रतिग्रहः राज्ञवृत्तिः प्रजागोप्तुम् अभिप्राते वा करादिभिः वयस्यस्तु वार्तावृत्तिश्च नित्यं ब्रह्मकुलानुगः श्रोत्रचत्वरशुश्रूषः वृत्तिश्च स्वामिनो भवेत् वार्ताविचित्रशालीन यायावरशिलोञ्चनं विप्रवृत्तिश्चतुर्देजं श्रेयसि चोत्तरोत्तरा जघन्यो नोत्तमं वृत्तिम् अनापदि भजन्नरः हृदे राजन्यमावत्सु सर्वेषामपि सर्वशः मृदाप्यां जीवेदः मृदेन प्रमृतेन वां सत्यानृदाप्यां जीवेदन्न स्ववृत्त्या कदञ्चन ऋदमुञ्चशिलं प्रोक्तम् अमृतं यदि आच्छिदं मृदं तु नित्ययांश्या स्यात् स्मृतं कर्षणं स्मृतं सत्यानृदं तु वाणिज्यं स्ववृत्तिर्नीचसेवनं वर्जयत् तां सदा विप्रः राजन्यश्च जुगुप्सितां सर्ववेदमयो विप्रः सर्वदेवमयो नृपः समहो तमस्तव शौचं सन्तोष शान्तिराजवं ज्ञानं दयाच्युतात्मत्वं सत्यं च ब्रह्महैर्लक्षणं शौर्यं वीर्यं तदिस्तेजस्त्याग आत्मजय क्षमा ब्रह्मन् यथा प्रसादश्च प्राक्षा च शत्रलक्षणं देवगुरुपच्युतेः भक्तिस्त्रीवर्गौ परिभूषणम् आस्तिक्यम् उद्यमो नित्यं नैपुण्यं वैश्यलक्षणं सूत्रस्य सन्निधिः शौचं सेवः स्वामिन्यमायया अमन्त्रयज्ञो ह्यस्तेजं सत्यं गो विप्रलक्षणं स्त्रीणां च पतिदेवानां तत्शुश्रूषा अनुकूलता तद्बन्धुषु अनुवृत्तिश्च नित्यं तत्प्रदतारणं सम्मार्जनो बले वाप्यां गृहमण्डलवर्तनैः स्वयं च मण्डितः नित्यं परिच्छदा कर्मवृक्षावचैः सात्वी दर्शयेन तमेन च वाक्यैः सत्यैः स्वयैः प्रेम्णा काले काले भजत् पदिं सन्तुष्टलोलुभा दक्षा धर्मज्ञः प्रियसत्यवाक् अप्रमत्ता शुचिस्निग्धः पदिं त्वपदितं भजेत् या पदिं हरिभावेन भजेत् श्रीरिव तत्परः हर्यात्मना हरेर्लोके पत्या श्रीरिव मोदते वृत्तिः शङ्करचादीनां तत्तत् कुलकृता भवेत् अचोराणाम् अपापानाम् अन्त्यचान्ते अवसायिनां प्रायस्वभावविहितो ऋणं धर्मयुगे युगे वेदतृप्तिः स्मृतो राजन्ये प्रत्यपश्चः च सर्वकृते वृत्त्यस्वभावकृतया वर्तमानस्वकर्मकृते हित्वा स्वभावचं कर्मः शनैर्निर्गुणतामियात् उप्यमानं मोहक्षेत्रं स्वयं निर्वीर्यतामियात् न कल्पते पुनः श्रुत्यै न कल्पते पुनः श्रुत्यै उक्तं द्विजं च नश्यति एवं कामाशयं चित्तं कामानाम्
कामानामधिसेवया विरज्येत यदा राजन् अग्निवत् कामबिन्दुभिः यस्य यल्लक्षणं प्रोक्तं पुंसवर्णापि व्यञ्चकं यदन्यत्रापि दृश्यते तत्तदेनैव विनिर्दिशेत् श्रीहरे नमः शरणमः गोविन्द गोविन्द अदत्वादशाध्यायः नारदवाच ब्रह्मचारी गुरुगुरुः वद असन्तान्तो पुरोहितम् आचारन् दासबन्धेचः गुरोः सुहृत्सुदृढसौहृदः रायं प्रादुरुपासितः कुर्वाज्ञार्कसुरोत्तमान् भवे सन्त्ये च यद्वाक् जमन् ब्रह्म समाहितः चन्त्यांस्य दीयेद गुरुराहुदश्चेद् सुयन्त्रितः उपक्रमे अवसाने च चरणव शिरसा नमेत् मेघल अजनवासांसिः जडादण्डकमण्डलून् विप्रयात् उपवेदं च दर्भपाणिर्यदोदितं सायं प्रातश्चरेत् भैक्षम गुरवेः तन्निवेदयत् वञ्चत यत्यनुज्ञातो न चेत् उपवसेत् क्वचित् सुशीलः मितबुक् दक्षः शतदानो जितेन्द्रियः यावदत्तं व्यवहरेत् स्त्रीषु स्त्रीनिर्जितेषु च वर्जयत् प्रमदाघातम् अगृहस्थो बृहत्व्रतः इन्द्रियाणि प्रमादीनि हरन्त्यपि यदिर्मनः केशप्रसादो उन्मर्तन स्नवणाप्यञ्चनादिकं गुरुस्त्रीभिर्युवतिभिः कार्येन आत्मनो युवः नन्वक्निः प्रमदानाम कृतकुम्भसमपुमान् सुधामवीरहोः जह्यादन्यथा यावदर्थकृत् कल्पयित्वात्मनः यावद् आभासमिदमीश्वरः तैदं दावन्न विरमेत् ततो ह्यस्य विपर्ययः एतत् सर्वं गृहस्थस्य समां नादं यदेरभि गुरुवृत्तिर्विकल्पेन गृहस्थस्यर्थगामिनः स्त्रियबलेघामिषं मधु सकन्दलेव अलङ्कारान् त्यजेयुर्ये धृतव्रताः उषित्वैवं गुरुकुलमत्वजः आदित्या अवबुद्ध्यच्च त्रयी साङ्गोपनिषदं यावदत्तं यदापरं तत्त्वापरम् अनुज्ञातः गुरो कामं यदीश्वरः गृहं वनं वा प्रव्रजेत् तत्र वा वसेत् आत्मो गुरवात्मनि च सर्वबोधे शौदोक्षजं बोधिः स्पदामभिः पश्येत् अप्रविष्टं प्रविष्टवत् एवं विधो ब्रह्मचारिः वानप्रस्थो यदि गृही चरन् विदितविज्ञानः परं ब्रह्मादिगच्छति वानप्रस्थस्य वक्ष्यामि नियमान् मुनिसम्मदान् यानादिष्टन् मुनिर्गच्छेत् ऋषिलोकं विहाञ्चसा न कृष्टपश्यम् अश्नीयात् अकृष्टं चाप्यकालतः अग्निपक्वम् अधाबम्बा हर्कपक्वम् उदाहरेत् वन्यश्च पुरोडासन् निर्भवेत् कालचोदितान् लप्ते नवे अन्नात्यः पुराणं तु परित्यजेत् अज्ञातमेव शरणम् ऊढजं वातृकन्दरं शयदे हिमवायुवग्नि वर्षार्कादवशात् स्वयं केशरोम नखस्मश्रु मलानि जडिलो ददत् कमण्डलवजने दण्डवल्गलाग्नि परिच्छदान् सरेत्मनः द्वादशाब्दान् अष्टौ वा चतुरो मुनिः तावेगं वा यदा बुद्धिर्न विपद्येत कृच्छतः यदा कल्पस्त्वक्रियायाम व्याधिभिर्जर्यात् वा आन्वीक्षिक्यं वा विद्यायाम कुर्यात् अणसनादिकम् आत्मन्यक्षेण समारोप्यः सम्यस्य अहममात्मतां हारणेषु न्यसेत् सम्यक् सङ्गातं तु यदा अर्हतः के काणिः वायुः निःश्वासां तेजस्यूष्माणम् आत्मवान् वो अप्सुसृक् श्लेष्म भूयानिः शितुः शेषं यदोद्भवं वाचमग्नस्वक्ताव्यां यन्त्रशिल्पं करावपि पादानि गत्य वयसः रत्योपस्थं प्रजापदौ नृत्योपायं विसर्गं च यथास्थानं विनिर्दिशेत् दक्षश्रोत्रं सनातेनः स्पर्शमत्यात्मनि त्वचं रूपाणि चक्षुषा राजन् ज्योतिष्यभिः निवेशयेत् अप्सु प्रचेतसा जिह्वं क्रियैर्घ्राणं शिदौ न्यसेत् मनोरविश्चन्द्रः बुद्धिः कवौ परे कर्मणि अत्यात्मना रुद्रः यदा अहं ममदा सत्पेण चित्तक्षेत्रः गुणैर्वैकारिकं परे अप्सुषितिमभो ज्योतिष्यदो
वायु नभस्य मुम कूढस्ते तश्च महदिः ततव्यक्ते अक्षरे च तत् इत्यक्षरतया आत्मानं चिन्मात्रम् अवशेषितम् इत्यक्षरतया आत्मानं चिन्मात्रम् अवशेषितम् ज्ञात्वात्मयो अधः विरमेत् तक्तयोनिरिबाणलः श्री हरे नमः शरण नमः गोपिकाजमनस्मरण गोविंद गोविंद अथ त्रयोदशाध्यायः नारदवाच अल्पस्तेवं परिव्रजः देहमात्रावशेषितः ग्रामीकरात्रविदिनः निरपेक्षश्चरन्महिम विप्रयाति अच्युसौ वासः कौपीनाच्छादनं परमत्यक्तं न दण्डलिङ्गादेरन्यत् किञ्चित् अनापतिः एक एव चरेद्भिक्षुः आत्माराम अणभाषयः सर्वबोधसुहृत्शान्तो नारायणपरायणः पश्येदात्मन्यदो विश्वं परे सदसदो अव्यये आत्मनं च परं ब्रह्म सर्वत्र सदसन्मये सुप्तप्रबोधयोः सन्धाव आत्मनो गतिमात्मदृक् तस्मिन् बन्धं च मत्संच मायामात्रं न वस्तुतः नाभिनन्द्यते ध्रुवं मृत्युम् अध्रुवमवास्य जीवितं कालं परं प्रतीक्षेत भूतानं प्रभवाप्ययम् नासश्चास्त्रेषु सज्जतः नोपजीवेत जीविकां वादवादं त्यजेत् तर्कान् वक्षं कञ्चन संशयेत् न शिष्यान् अनुबध्नीतः ग्रन्थान् नैवाप्यसेत् बहून् न व्याख्याम् उपयुञ्चेतः न रम्भान् आरभेत् क्वचित् न यदिराश्रमः प्रायो धर्महेतुर्महात्मनः शान्तस्य समचित्तस्य विप्रियात् उद वा त्यजेत् अव्यक्तलिङ्गव्यक्तार्थः मनुष्योन्मत्त बालवत् अविर्मोहवतात्मानं सदस्यः दर्शयन् प्रणाम अत्र उदाहरन्तम् इमम् इतिहासं पुरातनं प्रह्लादस्य च संवादं मणिराजकरस्य च तंसयानं दरोपस्तेः कावेर्यां सह्यसाणुनि रजस्वलस्य धनुर्देशे निगूढाम्बलदेशं ततः लोहविचरन् लोहतत्त्वविवित्सया यदो अमत्यैः कतिपयैः प्रह्लादः भगवत्प्रियः कर्मणा आकृतिभिर्वाचा लिङ्गिर्वर्णाश्रमादिभिः न विदन्ति जनायं वै सो असौ विधि न वेदि च तं नत्वाप्यच्च विधिवत् पादयोः शिरसा स्पृशन् विवित्सुरिदम् अप्राक्षीन् महाबाहवदो असुरः विवशिकायं तीवानमः सोत्यमो भोगवान् यदा वित्तं शैवत्यमवताम भोगः वित्तपतामिह भोगिनो खलु सो देहोऽयमपीवा भवति नान्यदां नदेशयाणस्य निरुत्यमस्त्यं ब्रह्मणो हार्तो यदि एव भोगः अभोगिनो अयं प्रदेहपीवा यदस्तत्पथ न क्षमं चेत् कविकल्पो निपुणतृक् चित्रप्रियकथसमः लोकस्य कुर्वतः कर्मशेषे तद्वीक्षिताभिवाम् आर्दवच स इत्यन्दैत्यवदिनः परिपृष्टमहामुनिः स्मयमानस्य तमप्यः तद्भागामृतयन्त्रितः ब्राह्मणवाच वेदेदम् असुरश्रेष्ठ ब्रवान् नन्वाद्यसम्मतः इहो परमयो नृणां यदात्मचक्षुषा यस्य नारायणो देवः भगवान् हृत्तद सदा भक्त्या केवलया अज्ञानं धुनोदिः स्वान्तमर्गवत् अदा विभ्रूमहे प्रश्नांस्तव राजन् यदा सुदम संभावनीयो ये भवान् आत्मनः शुद्धिमिच्छतां कृष्णायः भववाहिन्यः वयोक्यैः कामिरभूरयां कर्माणि खाद्यमाण अहम नानायोनिषु योजितः यदृशयः लोकमिमम प्रापितः कर्मभिः भ्रमन् स्वर्गाववर्गयोर्द्वारमध्यरश्चां पुनरस्य च अत्र विहितं वदिनं च सुखायान्याभणुत्तये कर्माणि कुर्वतां दृष्ट्वा निर्वृत्तः अस्मि विपर्यजम् सुखम् अस्यात्मनो रूपं सर्वेहो उपरतिस्तनुः मनसंस्पर्शजान् दृष्ट्वा वहन स्वप्स्यामि संविशन् इत्येतत् आत्मनः स्वार्थं सन्तं विस्मृत्य वैपुमान् विचित्रमसदि द्वैतेः घोरामाप्नोति संशुदेम जलं तदुद्भविश्चन्नं हित्वाग्न्यः जलकाम्यया मृगदृष्टम् उपादावेत् यदन् यत्र दृक्स्पदः देहादिभिर्दैवतन्त्रेरात्मनः सुखमीह्यतः दुःखात्ययं चाणीहस्य क्रियाभोगमोगाः कृतः आध्यात्मिकादिभिर्दुःखैरविमुक्तस्य कर्कचित्तमर्त्यस्य कृच्छो उपनदैरर्थैः कामैः क्रियेत कं पश्यामि धनिनां क्लेशं क्लुप्तानाम् अजितात्मनां वयत् अलप्तरित्राणां भरतपथो अभिविशङ्किनां
राजदश्चोरदः सत्रो स्वजनात् पशुपक्षितः अर्तिभ्यः कालदः स्वस्मान् नित्यं प्राणत्वद्वयं स्वोगमोहभयक्रोधराहक्लैप्य शमादयः यन्मूलः स्युण्डमज्जह्यात् स्पृहं प्राणार्थयोर्बुधः मधुघारं महासर्वौ लोके अस्मिन्नो गुरुत्तमौ वैराग्यं परिदोषं च प्राप्तः यच्छिक्षया वयं राग सर्वकामेभ्यः शिक्षितो मे मधुप्रदां तत्साप्तं मधुवत् वित्तं हत्प्राप्त्यन्यो हरेत्पदिम अणिह परिदुष्टात्मः यथोच्चोपणदात् अहं नो चेच्छये बह्वहानि महाकीरिव सत्त्ववान् क्वचिदल्पं क्वचित् बोरिः पुञ्चान्नम स्वात्पस्पादु वा क्वचित् बोरि गुणभेदं गुणहीनं मुद क्वचित् सत्तयो वा हृदम क्वाभिः कदाचिन्न माणवर्जितं पुञ्च भक्त्वात् कस्मिंश्चित् दिवानक्तं यथुच्चया स्वामं दुघोडमजनमं क्षीरम बल्गलमेव वा अस्य अन्यदपि सम्प्राप्तं दुष्टधीरहं क्वचिच्चये धरोपस्थे तृणपर्णास्म भस्मसु क्वचित् प्रासादपर्यङ्गे कशिपौ वा परेचया क्वचित् स्नादः अनुलिप्ताङ्गः सुवासः स्रग्व्यलङ्कृतः हदेवास्पैश्चरे स्वाभिः दिग्वासा गृहवत् विभो नाहं निन्ते न च स्तौमि स्वभावविषमं जनम एद संशय आशासहे उदैगात्म्यम महात्मने विकल्पमज्जुह्याच्चित्तवतां मानस्यात्तविप्रमे मनोवैकारिके हुत्वा तन्मायायां जुहोत्यनु आत्मानबोधतां मायां जुहुयात् सत्यतृङ्मुनिः तदनिधिहो विरमेत् स्वानुभूत्या आत्मनि स्थितः स्वात्मवृत्तं मयेत्तं ते सुगुप्तमभिवर्णितं व्यभेदं लोकशास्त्राभ्यां भवान् हि भगवत्परः अर्धवच धर्मं पारमांस्यं वै मुनिः श्रुत्वा सुरेश्वरः बोधयित्वा तदप्रेद आमन्त्र्य प्रयुगौ गृहं श्रीहरे नमः शरणं गोविराजस्मरण गोविन्द गोविन्द अथ चतुर्दशाध्यायः युधिष्ठिरोवाच गृहस्थयेदं पदवीं वेदिनः येन चाञ्जसा यादिदेवर्षे ब्रूहि मातृशो गृहमौदतीः अर्धवच गृहेषु अवस्थितो राजन्यक्रियः कुर्वन् गृहोचितः वासुदेवार्पणं साक्षात् उवासीत महामुनिन् शृण्वन् भगवद अभीक्ष्णम् अवतार कथामृतं सत्तदानो यदा कालम् उपशान्तजनाव्रतः सत्सङ्गच्छडगैः सङ्गम् आत्मजादिषु यमुच्येन मुच्यमाणेषु स्वयं स्वप्नवतुत्थितः यावदत्तमुवासिनो देहे गेहे च पण्डितः विरक्तरक्तवत् तत्र नृलोके नरदं यशेत् ज्ञादीयपुत्रो पुत्रः प्रातरः सुहृदा अपरे यत्वदन्ति यदिच्छन्ति चाणुमोदेदनिर्ममः दिव्यं भवं चान्तरिक्षं वित्तमच्युतनिर्मितं तत् सर्वमुपपुञ्चान एतत् कुर्यात् स्वतो बोधः यावत् म्रियेत् जडं तावत् स्वत्वं हि देहिनाम् अधिगमयो अभिमन्येत् स स्तेन दण्डमर्हति मृगोष्ठकर्कमर्काकुं सरिसृपुगकमक्षिकाः आत्मनः पुत्रवत् पश्येत्तैर्येषाम् अन्तरं क्रियत् त्रिवर्गं नाधिकृच्छेनः भजदः गृहमेत्यपि यदा देशं यदा कालं यावद्दैवोपपादितम् आस्वाहन्ते अवसायुप्यः कामन् संविभजेत् यदा अप्येघाम् आत्मनो दारं ऋणं स्वत्वग्रहो यतः जह्यात् यदत्तं स्वप्राणान् हन्यात् वा पितरं गुरुं तस्यां स्वत्वं श्रियां जह्यात् यस्तेनः ह्यजितो द्विजितः कृमिविट्टपस्मनिष्ठान्तं क्वेदं दुश्चं कलेवरं क्व तदीयरधिर्भार्यां क्वायम् आत्मा नपश्यतिः चित्तयज्ञावशिष्टार्थैः कल्पयेत् वृत्तिमात्मनः शेषे स्वत्वं त्यजन् प्राज्ञः पदवीं महतां वियात् देवान् ऋषीन् नृपोतान् हि पितॄणात्मानम् अन्वहं स्ववृत्त्या गतवित्तेन यजेत पुरुषं पृथक् यह्यात्मनो अधिकारात्याः सर्वः स्युर्यज्ञसम्पदः वैधानिकेन विधिनः अग्निहोत्रादिना यजेत् न शक्तिमहुतो अयं भगवान् सर्वयज्ञभुक् यज्येदः विषादाचन्यता विप्रमुखे हुदहि तस्मात् ब्राह्मणदेवेषु मत्यादिषु यदार्हतः दैस्तैः कामतिश स्वैनं प्रयच्छत्यक्तं ब्राह्मणाननु कुर्यादाभ अपरपक्षीयं मासि प्रोष्ठपदे त्वचः शातम्
पितृ यथा वित्तवान् तत्पन्दूर्णां च वित्तवान् अयनः विशुभे कुर्यात् व्यदीपादे दिनक्षये चान्द्रादित्योपराके च द्वादशी श्रवणेषु च तृतीयायां शुक्लपक्षे नवाम्याम् अध कार्तिके सदस्रुषु अप्यष्टकासु हेमन्ते शिशिरे तथा माघे च शीतसप्तम्यां महरागा समागमे रागयः चाणुमत्यच्च वा मासक्षाणि युधान्यपि द्वादश्याम् अनुराधाः स्यात् श्रवणस्तिश्च उत्तरः दिशुषु एकादशी वा आसु जन्मक्षश्रोणयोगयुक् त्रयदशयस्य कालः दृढं श्रेयो विवर्तनः कुर्यात् सर्वात्मने इदेषु श्रेयो अमोघं तदायुषः येष स्नानं जपो होमं व्रतं देवद्विजार्चनं पितृदेवन्तृभूतेभ्यो यत्तत्तं तत्यनस्परं संस्कारकालो जायायाः अवत्यस्यात्मनस्तदा वेदसंस्था हृदहश्च कर्मण्यप्युतये नृप आदिदेशनं प्रवक्ष्यामि धर्मादिश्रय आवाहान् सवै पुण्यतमो देश सत्पात्रं यत्र लभ्यते बिम्बं भगवद् यत्र सर्वमेतच्चराचरं यत्र ब्राह्मणकुलं तपोविद्यादयान्विदं यत्र यत्र हरेरक्षा सदेश श्रेयसाम्पदं यत्र गङ्गादिगो नद्यः पुराणेषु च विश्रुतः सरांसि पुष्करादीनि क्षेत्राणि अर्हाश्रितान् युध कुरुक्षेत्रं कयशिरः प्रयागः पुलहाश्रमः नैमिषं पाल्गुणं सेधो प्रभासो अध कुशस्थली वाराणसी मधुपुरी पंबः बिन्दुसरस्तदा नारायणाश्रमोऽनन्तः सीतारामाश्रमादयः सर्वे कुलाचला राजन् महेन्द्रमलयादयः ये दे पुण्यतमा देश हरिरच्चाश्रिताश्च ये वेदान् देशान् निषेवेदे श्रेयस्कामुख्यभिक्षसः धर्मो ह्यत्रे हिद पुंसां सकर्षादिपडोदयः पात्रं तत्र निरुक्तं बहिः कविभिः पात्रवित्तमिः हरिदेवैकवोद्भिः यन्मयं वै चराचरं देवर्षयर्हत्सु वै सत्सु तत्र ब्रह्मात्मचादिषु राजन्यत् अक्रभोजायां मदः पात्रदयाच्युतः जीवराशिभिरागीर्णः आण्डकोश अङ्ग्रिभो महान् तन्मूलत्वात् अच्युतो ज्या सर्वजीवात्मदर्पणं पुराञ्जनेन सृष्टानि धृतिर्यकृषिदेवतः सेतः जीवेन रूपेणः पुरेषु पुरुषोख्यसो देशेषु भगवान् राजस तारतम्येन वर्तते तस्मात् पात्रं हि पुरुषः यावान् आत्मा यदे दुष्पादेशां विदो दृढम् अवज्ञानात्मतां नृप त्रयदादिषु हरेरच्चा क्रिया हि कविभिः कृता तदो अच्छायं हरिं केचित् संसत्ताय सबद्यः उवास्तावि नार्तदा पुरुषत्विषां पुरुषेष्वभिराजन्त सुपात्रम ब्राह्मणं विदुः तपसा विद्यया दृष्ट्या दत्ते वेदं हरेस्तनुं नन्वस्य ब्राह्मण राजन् कृष्णस्य जगदात्मनः पुनन्तपादरजसा त्रैलोक्यमे दैवदं महत् श्रीहरे नमः। इति श्रीमद्भागवते महापुराणे पारमहंस्य संहितायां प्रथमस्कन्धे सदाचारनिर्णयो नाम चतुर्दशोऽध्यायः। श्री नमः शरणं नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ पञ्चदशोऽध्यायः। नारदवाच कर्मनिष्ठात्वजा केचित् लभोनिष्ठान्तभापरे स्वाध्याय अन्ये प्रवचने ये केचित् ज्ञानयोगयोः ज्ञाननिष्ठायते यानि हि कन्यानि अनन्त्यमिच्छता दैवे च तथा भावे स्यादितरेभ्यो यथार्हः त्वौ दैवे पितृकार्ये त्रिनैहिकम् उभयत्र वा भोजयत् सुसंवृत्त अभिहेसातः सूर्यान्न विस्तरं देशकालोचितश्रत्ता द्रव्यपात्रार्हणानि च सम्यक् भवन्ति न इदानीं स्तरात् स्वजनार्पणात् देशकाले च सम्प्राप्तेः मुन्यन्नं हरिदैवतं सत्तया विधिवत् पात्रे न्यस्तं कामदुःखक्षयं देवस्य पितृभूतेभ्यः आत्मनः स्वजनाय च अन्नं सर्वविपणं पश्यत् सर्वं तत् पुरुषात्मकं न तत्यतामिषं शात्ये न चात्यात् धर्मतत्त्ववित् मुन्यन्न हि स्यात् परा प्रीतिर्यथा न पशुहिंसया नैदातृष परो धर्मं नृणां सद्धर्ममिच्छतां न्यासो दण्डस्य बोधस्य मनोवाक्कायजस्य यः एक कर्म मयानुयज्ञान ज्ञानिनः यज्ञवित्तमः आत्मसंयमने अनीह जुह्वति ज्ञानदीपिते द्रव्ययज्ञर्यक्षमाणं दुष्टः बोधानि बिप्यति
येषकमाकरुणो अन्यतादज्ञः क्यासुतृप्य ध्रुवम् तस्मादैव उपपन्नेनः मुन्यन्नेनापि धर्मवित् सन्तुष्टाहरः कुर्यान् नित्यनैमित्तिकी क्रियः विधर्म परधर्मश्च आभास उपमा चलः अधर्मसाः पञ्चेम धर्मश्च अधर्मवत् चेत् धर्मपादो विधर्मस्यात् परधर्मो अन्यचोदितः उपधर्मस्तु पाखण्डः दम्भः शब्दविच्चलः यश्चया कृतः पुंभिराभासो ह्याशमात् पृथक् स्वभावविहितो धर्मः कस्य नेष्टप्रशान्तये धर्मार्थमभिदेहेद यात्रार्थं वादनोदनम् अनिघनिघमानस्य महाहेरिव वृत्तिदा सन्तुष्टस्य निरीहस्य स्वात्मारामस्य यत्सुखं हृदस्तत्तु कालं लोपेनः तावदः अर्थेहया विदिशः सदा सन्तुष्टमनसः सर्वासुखमया दिशः शर्कराकण्ठकादित्यो यदोपाणत् पदस्य शिवं सन्तुष्टकेन वराजन्न वर्तेतापि वारिणाम् औपस्थ्यजह्य कार्बन्यात् गृहपालायते जनः औपस्थ्यजह्य कार्बन्यात् गृहपालायते जनः असन्तुष्टस्य विप्रस्य तेजो विद्यातपो विजशः शवदिन्द्रियलौल्येन ज्ञानं चैवावगिर्यते कामस्य अन्तं च श्रुतव्यं क्रोधस्य यैदित् फलोदयात् जनो यादिनलोपस्यः जित्वा पुक्त्वा दिशोपपः पण्डिता बहवो राजन् बहुज्ञः संशयच्छितः सदसस्पतयो अव्यैः असन्तोषात् पतन्त्यतः असङ्कल्पात् जयेत् कामं क्रोधं कामविवर्जनात् अर्थानत्यक्षया लोभं भयं तत्पापमर्शनात् आन्वीक्षिक्या शोकमोहो तम्बं महदुपासया योहान्तरायान् मौननः हिंसां कायतनीहया कृपया बोधजं दुःखं दैवं जह्यात् समाधिना आत्मजं योगवीर्जने नित्रं सत्त्वनिषेवया अजस्तमस्य सत्त्वेन सत्त्वं चोपशमेन च एतत् सर्वं गुरोर्भक्तिः पुरुषः ह्यञ्जसा जयेत् यस्य साक्षात् भगवतिः ज्ञानदीपप्रदे गुरौ मर्त्या सत्ये श्रुतं तस्य सर्वं कुञ्जरशौचवत् एष वै भगवान् साक्षात् प्रधानपुरुषेश्वरः योगेश्वरेण विमृत्याङ्घ्रि लोकोऽयं मञ्जते नरं षड्वर्गसंयमैकान्ताः सर्वः नियमचोदनाः तदन्त यदिनो योगान् आवहेयुः समावहः यदा वार्तादयो ख्यातः योगस्यात्यं न बिभ्रति अनर्थाय भवेयुस्तिः पुत्रमिष्टं तथा सतः यश्चित्तविजये यत्तः स्यान्नित्सङ्गो अपरिग्रहक येहो विविक्तशरणो भिक्षुभिक्षामिदासनः ऐसे सुजौ समय राजन् संस्थाप्य आसनमात्मनः स्थिरं समं सुखं तस्मिन् आसीत् दद्वङ्ग ओमिदिः प्राणापानः सन्निरुन्त्यात् पूर्वकुम्भकरे च भि यावन् मनस्त्यजेत् कामान् स्वनासाकृनिरीक्षणः यतो नेत्सरधिः मनकामहदं भ्रमत् अधस्ततो हुबहृत्य हृदि सन्त्याचणैर्बुधः एवम् अप्यसदच्चित्तं कालेन अल्पीयसा यदे अनीशं तस्य निर्वाणं यात्यनिन्तनं वह्निवत् कामादिभिरनाद्वित्तं प्रशान्ताखिलवृत्ति यत् चित्तं ब्रह्मसुखस्पृष्टं नैवोत्तिष्ठेत् कर्हिचित्त यप्रव्रज्य गृहात् पूर्वं त्रिवर्गौ अवणात् पुनः यदि सेवेत तान् भिक्षुः सवैः वान्तास्यावत्रवः येष देहस्पृदो आत्मः मध्यः विष्कृमि भस्मसात् दयेनम् आत्मसात् कृत्वः श्लाघयन्ति क्षभः सत्तमः गृहस्थस्य क्रियात्यागो ददत्यागो बडोरवि तपस्विनो ग्रामसेवा भिक्षुरिन्द्रियलोलता आश्रमावसदः छेदे अल्पाश्रमविडम्बकाः देवमाया विमूढांस्तान् विवेक्षेदा अनुकम्पया आत्मानं चेत् विजानीयात् परमज्ञानदुदाशयः किमिच्छन् कस्य वा हेतोर्देहमपुष्णादिलम्पडः आहु शरीरं रतिमिन्द्रियाणि हयान् अभीषुन् मणयन्त्रियेशं वत्मानि मात्रः दृष्णां च सूदम सत्वं बृहत् बन्धुरमीश सृष्टम् अक्षं दशप्राणम् आधर्मधर्मौ चक्रे अभिमानं रदिनं च जीवं तडर्हि तस्य प्रणवं पठन्ति सरं तु जीवं परमेव लक्ष्यं राहुद्वेषश्च लोभश्च शोकमोहो भयं मदः मानो अपमानो असूया च माया हिंसा च मत्सरः अजप्रमादसंशुद्नित्रः सत्प्रवस्त्येवं मादयः अजस्तमप्रकृतिः सत्त्वप्रकृतिः क्वचित् यावन्रुखाय रदम् आत्मवशोपकल्पं दत्ते गरिष्ठशरणार्चनया दिशादं ज्ञानासिमच्युतबलो तदस्तशत्रुः
स्वराज्यदुष्टः उपशान्त इदम विजह्यात् नो चेत् प्रमत्तम् असदिन्द्रिय वाजसूदः यत्वत्पदं वृषयदस्युषु निक्षिपन्ति देहदस्य वः सहयसूदममुम तमो अन्ते संसारकोप ऊरुमृत्युभये क्षिपन्ति प्रवृत्तं च निवृत्तं च त्रिविधं कर्म वैदिकम् आवर्तेत प्रवृत्तेन निवृत्तेन अश्नुते अमृतं हिंसं द्रव्यमयं काम्यम् अग्निहोत्रात्यशान्तिदम् दशश्च पौर्णमासश्च चातुर्मास्यं पशुसुदः यदिष्टं प्रवृत्ताख्यं हुदं प्रहुदमेव च वर्तं सुरालया राम को वा जिव्यादिलक्षणं द्रव्यसूक्ष्मविभागश्च दोमहोरात्रि अपक्षयः अयनं दक्षिणं सोमहो दर्श ओषधिवीरतः अन्नं चेत् इति स्मेष पितृयानं पुनर्भवः एकैकस्येन अणुपूर्वं बुद्धः बुद्धेः जायते निषेकादिश्मशानान्तैः संस्कारः संस्कृतोत्वचः इन्द्रियेषु क्रियायज्ञानं ज्ञानदेवेषु जुह्वदिः किन्तु ज्ञानि मनस्योर्मम वाचः वैकारिकं मनः वाचं वर्णसमां नाये तमोङ्कारे स्वरे न्यसेत् ओङ्कारं बिन्तं नादितं तं तु प्राणे महत्यमम अग्निसूर्यं दिवा प्राप्नः शुक्लः जहोत्तरम स्वराट् स्वस्य दैजसः प्राच्यस्तुर्यः आत्मः समन्वयात् देवयानमिदं प्राहुर्बद्धः बद्धानुभूर्वशः आत्मयाज्यो उपशान्तात्मा ह्यात्मस्थो न निवर्तते ये यदेः पितृदेवानाम् अयनेः वेदनिर्मितिः शास्त्रेण चक्षुषा वेदः जनस्तो अपि न मुख्यधिः आदावन्ते जनानं सत्यबहिरन्त परावरं ज्ञानज्ञेयं वचो वाचं तमोज्योतिस्त्वं स्वयम् आबादिताभिः यावासो यदा वस्तुतया स्मृतः दुर्गतत्वादैन्द्रियकं तत्पदत्त विकल्पितम् शित्यादीनां विहातानां सायान् कथमाभिः न संगतः विकाराभिः पृथक् नान्विदो मृषा दावद अवयवित्वाश्च तन्मात्रा अवयवैर्विना न स्योर्ह्यसत्यवयविन्यासन् अवयवो अन्ततः स्यात् सदृश्यं भ्रमस्तावत् विकल्पे सति वस्तुनः जागृत्स्वभावो यदा स्वप्ने यदा विधि निषेधता भावात्वैदं क्रियात्वैदं द्रव्यात्वैदं तदात्मनः वर्तयन् स्वानुभूत्यः क्रीन् स्वप्नान्तुनुते मुनिः कार्यकारणवस्तैक्यमर्शनं कार्यकारणवस्तैक्यमर्शनं पडदन्तुवत् अधस्तत्वात् विकल्पस्य भावात्वैदं तदुच्यते यद्ब्रह्मणि फले साक्षात् सर्वकर्मसमर्पणं मनोवाक्कदनुभिः पार्थ क्रियात्वैदं तदुच्यते आत्मजाया सुधादीनां मन्येषां सर्वदेहिनां यत् स्वात् कामयोरैक्यं द्रव्यात्वैदं तदुच्यते यस्य वा निषिद्धं वा स्यात् येन यत्र यतोऽन्तवः स देने हेद कर्माणि नरो नान्यर् अनापदि येदिरन्यश्च वेदोक्तवर्तमानः स्वकर्मभिः गृहे अभ्यस्य गतिं ज्ञायात् राजं सत्यभक्तिवाङ्नरः यदा हि यूयं नृपदेव दुस्त्यजात् आपत्कणात् उत्तरदात्मनः प्रभोः यत्पादभङ्गेरुह सेवया भवान् आहर्षिन् निर्जितदिग्गज क्रदुन् अहं पुराभवं कश्चित् गन्धर्व उपबर्हणः नाम्नादीते महाकल्पे गन्धर्वाणां सुसम्मतः रूपपेशलम् आयुज्य सौगन्त्य प्रियदर्शनः स्त्रीणां प्रियतमो नित्यं मत्तस्तु पुरुलम्बडः एकदा देवसत्रे तु गन्धर्वाप्सरसां गणाः उपहोदा विश्वसुग्भिः हरिकादोपगायने अहं च गायंस्तत्विद्वान् स्त्रीभिः परिवृतो गतः ज्ञात्वा विश्वसुजस्तन्महे हेरणं सेपुरोजसा या हि त्वं श्रोत्रतामासुः नष्टश्रीः कृतहेरणः दावदास्यामहं जज्ञे तत्राभिः ब्रह्मवादिनां शुश्रूषया अनुशङ्केन प्राप्ताहं ब्रह्मपुत्रतां धर्मस्य गृहमेदीयो अर्णतः पावनाशनः गृहस्थयेन पदवीम् अञ्जसा न्यासिनां यत् यूयं त्रिलोके बदभूरिभागः लोकं पुराण मुनयो अभियन्ति येषां गृहाणावसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं स वा अयं ब्रह्म महत्विमुख्यं कैवल्यनिर्वाणसुखानुभूतिः प्रियसुहृत्वः खलु माधुरेय आत्मार्हणीयो
यदिकृतमूढश्च न यस्य साक्षात् भवपद्मजादिभिः न यस्य साक्षात् भगवत्पचादिभिः रूपं धियः वस्तुतयोपवर्णितं मौनिन भक्त्योपशमेन पूजितः प्रसीदतां येष स सात्वतां पतिः शिशुवाच इति देवर्षिणा प्रोक्तं निसंजः भरतर्षभः पूजयामास सुप्रदः कृष्णं च प्रेमविह्वलः कृष्णपार्थ उवामतृह्य पूजित प्रयो मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थ परमविस्मितः इति दाक्षायणिनं ते पृथक् वंशाः प्रकीर्तिताः देवासुरमनुष्यात्या लोहा यत्र चराचराः देवासुरमनुष्यात्या लोहा यत्र चराचराः इति श्रीमद्भागवते महापुराणे वैयासिकम् अष्टादशसहस्रं पारमहंस्यां संहितायां सप्तमस्कन्धे प्रहलादानुचरिते युधिष्ठिरनारदसंवादे सदाचारनिर्णयो नाम पञ्चदशोऽध्यायः इति सप्तमस्कन्धः हरिः ओं तत्सत्। ओं नमो भगवते वासुदेवाय। श्रीमद्भागवते महापुराणम् अष्टमस्कन्धः प्रथमोऽध्यायः। राजोवाच स्वायम्भुवस्त्येह पुरवंसायं विस्तराच्युतः यत्र विश्वसृजां सर्गो मनुनन्यान् वदस्पनः। श्रीहरे नमः। शर्मशरे नमः। गोपिका जीवनस्मरणं गोविंद गोविंद। जय ஜானகாந்தஸ்மரணம் ஜெய ஜெய ராம ராம. ஸ்வஸ்தி பிரஜாப்பியா பரிபாலயந்தாம். இதோட 7 ஸ்கந்தம். இதோட 3வது நாள் பாராயணம் பூர்த்தி அடையுது. 4வது நாள் பாராயணம் அப்புறம் பாராயணம் பண்ணலாம். ராம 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 ராம. சீதாபதி ராம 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 ராம் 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 राम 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 राम। श्री राम नाम सिंह की जय। स्वस्ति प्रजाप्य परिपालयन्तां न्यायेन मार्गेण महिमैषः हो ब्राह्मणेभ्यः सोमस्ते नित्यं लोकाः समस्ताः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणाय इति समर्पयामि। सर्वं श्री रामार्पणमस्तु। राम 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 राम। सकल साधु मंडली की जय। सद्गुरु महाराज की सकल साधु मंडली की जय। राम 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 राम। सिद्ध राम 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 राम। श्री राम सिंह की जय। आंजनेय स्वामी की जय। राम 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 राम।